ಏನು ಕೋರಿಕೆಗಳಿವೆ ಅದನ್ನು ದೇವರ ಮೇಲೆ ಭಾರ ಹಾಕಿ ಭಕ್ತಿಯಿಂದ ಕೈಮುಗಿದು ಪ್ರದಕ್ಷಿಣೆ ಹಾಕಿದಲ್ಲಿ ನಿಮಗೆ ದೇವರ ಆಶೀರ್ವಾದ ಅನುಗ್ರಹ ಸದಾ ಇದೆ ಎನ್ನುವ ಹೇಳುವ ಮೂಲಕ ಭಕ್ತಾದಿಗಳು ಯಜ್ಞಕ್ಕೆ ಬೇಕಾದಂತಹ ವಸ್ತುಗಳನ್ನು ಹಾಗೂ ನಿರಂತರ ಅನ್ನದಾನ ಸೇವೆ ಇರುವುದರಿಂದ ಅನ್ನದಾನಕ್ಕೆ ಬೇಕಾದಂತಹ ಅಕ್ಕಿ, ಬೆಲ್ಲ, ತೆಂಗಿನಕಾಯಿ ಇನ್ನಿತರ ವಸ್ತುಗಳನ್ನು ನೀಡಿ ಅನ್ನದಾನಕ್ಕೆ ಪ್ರೋತ್ಸಾಹ ಕೊಡಬೇಕಂತ ಹೇಳುತ್ತಾ ಎಲ್ಲರೂ ಕ್ಷೇತ್ರಕ್ಕೆ ಬಂದು ದೇವರ ಕೃಪೆಗೆ ಪಾತ್ರರಾಗಬೇಕಾಗಿ ನಿಮ್ಮಲ್ಲಿ ಕೋರ್ತಿದ್ದೇವೆ. नारायण भगवान की जय। सभी भक्तजन, सभी यजमान बंधु यथास्थान अपना स्थान ग्रहण करें। सबके जल पात्र में जल होना चाहिए, लोटा जो है जल होना चाहिए, सबके पास साकला होना चाहिए। सभी स्थान अपना ग्रहण कर लें अविलंब। सभी कुंडाचार्य महोदय अपने अपने कुंड पे पहुंचे, कुंड प्रज्वलित करें। सब यजमान साकला लेकर के बैठे अपने अपने स्थान पर। आज के प्रधान यजमान, मुख्य यजमान, क्या नाम है उनका? जो वहाँ बैठे थे दाढ़ी वाले, क्या नाम है? विवेक अर्जुन जी आए नहीं अभी। श्री लक्ष्मी नारायण महायज्ञ के समस्त यजमान बंधु, सभी यजमान यथाशीघ्र अपने स्थान पर आ जाएं ताकि हवन का कार्य सुचारू रूप से प्रारंभ हो सके। सभी कुंडाचार्य कुंड की व्यवस्था, हवन सामग्री की व्यवस्था देख लें। सभी कुंडाचार्य कुंड की व्यवस्था देख लें, सब बना लें कुंड की व्यवस्था। जल सबके पास होना चाहिए, जल पात्र में सभी के पास जल होना चाहिए। चल रही है, देखो जरा नीचे। अच्छा, धीरे धीरे प्रज्वलित होगी। वही चाहिए, बोले हैं ना सुबह जाइए लकड़ी लेके आइए। हम एमपी जाते थे, हम आ ही नहीं पाते वापस, हमको एमपी जाना पड़ता। अरे यहीं पे मिल जाएगा, एमपी नहीं जाना है, बस यहीं पे थोड़ा सा संपर्क बढ़ाना है बस। अच्छा, आ जाए। बोले आप किस यजमान महाराज, पंडित जी आपके यजमान सब आ गए? राघव परसोत्तम नहीं आए हैं। ये इधर सब आ गए पंडित जी? उनके पुत्र नहीं आए हैं, वो नहीं आएंगे शायद। नहीं आए फिर से करना कदा। पूर्ण हो गए हैं, आने वाले नहीं गए, ये आएंगे अभी। ये लगता है स्टेज पे आ गए। सिंगल है ना? मैं तो ऊपर चले अपना थाली लेके बैठो। चलिए, ये दोनों कहाँ रह गए? तू उधर रख देगी तो मेरा क्या होगा? मेरे को ही वही डालना है। अरे महाराज ये साकल एक और में दीजिए ना मुझे। ये रखा प्लेट, प्लेट में दे दीजिए। इसको पकड़िए। हाँ पकड़िए, दोनों हाथ से पकड़िए, दोनों हाथ से। ज़्यादा ज़्यादा हो जाए, चलना तो चाहिए। इनके पास वही जो मिला रहे वही रखवा दीजिए, वही पूरा रखवा दीजिए। हाँ पूरा का पूरा। हम ही डाल दे पूरा। तो घी भी तू डाल ले, सब तू डाल ले। इसमें थोड़ा ध्यान दीजिए, जल रहा है लेकिन अभी समय समय वही तरपा हम की तरह हम भी लेके कटोरी घी उड़ेलते रहे, आधा एक दिन जल जाएगा। देखो देख रहे हो कितना पत्ते पे डाल रहा है सुबह से। ये मध्यम मध्यम चल रहा है। इसको अच्छे से जला, मध्यम मध्यम से जला। जलाएंगे देवी जी, जलाएंगे, वेट। ये बहुत अच्छा जलाते हैं। आप भी जलाइए फिर। ये फिर जला देंगे तो जला देंगे। पंडित जी को अच्छे से पता, जलाते बहुत अच्छे से। अच्छा होगा। आया भी तो है आपको अग्नि इसमें डालने के लिए। फिर वाह, आप जलिए, जब सही बोला था। इनके पास अरे बाप रे, जलाने का एक्सपीरियंस बहुत तेज है। भाभी भी मजे ले रहे हैं, देख लो भैया। श्री लक्ष्मी नारायण महायज्ञ के जो यजमान अभी नहीं आए हैं, जो भी यजमान बंधु अभी नहीं आए हैं, 2 मिनट के अंदर आ जाएं, फिर यज्ञ। हवन चालू कर दिया जाएगा। हवन प्रारंभ हो जाएगा 2 मिनट में। यथाशीघ्र आ जाएं यज्ञ के यजमान जो यज्ञशाला में नहीं आए हैं। 2 मिनट और वेट किया जाएगा, 2 मिनट में हवन प्रारंभ हो जाएगा। ये अगर कोई नंबर जानता है तो उनको फोन करे भैया, 2 यजमान को इनका नंबर है, उनका फोन करके पूछिए। ये उनका नंबर है क्या जो सुबह वहाँ बैठे थे? हाँ हाँ, अभी कहाँ रह गए वो तो उनसे बात करो। नंबर हो तो बात करो, कहाँ रह गए? जुगेश के नाम उमेश सब कंप्लीट। साकला सब दे दे, भगवान और बनवा ले साकला। हाँ, 2 1.5 आवृत्ति होगा, भगवान और बनवा लो इसमें। लंबोदरं परमसुन्दरमेखदान्तां पीताम्बरां त्रिनयनां परमां पवित्रां ओद्याद्दिवाकरनिभो ज्वलकान्तिकान्तां विघ्नेश्वरां सकलविघ्नहरां नमामि। गरम हो जाए तो जले। कहाँ रखे दाम मेन जजमान आ ये जुगेश नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियता प्रणता स्मः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं सशङ्खचक्रं सकरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजं। या श्रीः स्वयं सुकृतिनां भवनेष्वलक्ष्मी पापात्मनां कृतधियान हृदयेषु बुद्धिं श्रद्धा सतां कुलजना प्रभवस्य लज्जा तां त्वां नतास्म परिपालय देवी विश्वम्। देवी प्रपन्नार्ति हरे प्रसीद प्रसीद मातर जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमेश्वरी देवी चराचरस्य। आधारभूता जगतस्त्वमेका महेश्वरूपेण यत स्थितासि अपां स्वरूपा स्थितया त्वयैतत् दाप्यायते क्लेशमलंगवीर्ये। एक बार प्रेम से बोलेंगे लक्ष्मी नारायण भगवान की जय। हमारे इस श्री लक्ष्मी नारायण महायज्ञ के जो भी मुख्य यजमान हैं वो शीघ्र अतिशीघ्र यज्ञ मंडप में आवें। धन्यवाद। नाम क्या है उनका? विवेकार्जुन जी। मुख्य यजमान का श्री नाम विवेकार्जुन जी शीघ्र अतिशीघ्र यज्ञ मंडप में आवें। उनके जगह पे वहाँ दो ब्राह्मण बैठे हैं, एक ब्राह्मण यहाँ बैठे हैं। यज्ञ प्रारंभ किया जाए, इतना वेट नहीं किया। सभी यजमान अपने ऊपर जल का छींटा लगाएंगे, ऊपर जल छिड़केंगे। सभी लोग अपने ऊपर जल छिड़कें। सभी यजमान अपने ऊपर जल का छींटा लगाएं। ओम अपवित्रः पवित्रो वा सर्वावस्थांगतोऽपि वा यः स्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरः शुचिः। पुण्डरीकाक्षः पुनातो, पुण्डरीकाक्षः पुनातो इत्यात्मानं हवन सामग्रीं च सम्प्रोक्ष। आइए महाभागस्य विवेक नागार्जुन भैया आ गए हैं, आ जाइए। धन्यवाद धन्यवाद। हेलो। धन्यवाद महाभागस्य, अपना स्थान ग्रहण करें। हेलो। ठीक, कोई नहीं। श्री राधे। अपने स्थान पे शांडिल्य स्थान छोड़ पे बैठाइए भैया को। सभी लोग 3 बार आचमन करेंगे। लेफ्ट हैंड से राइट हैंड पे 3 बार जल गिरा को उसको पान करना है, 3 बार जल पीना है। कुंडाचार्य बताएं अपने यजमानों को 3 बार जल गिराएं। ओम केशवाय नमः, ओम माधवाय नमः, ओम नारायणाय नमः। 3 टाइम। उसके बाद हाथ धो लेना है। हस्तौ प्रक्षाल्य ऋषिकेशाय नमः। ध्रुवः प्रजावत्पुनाम्य छिद्रेण पवित्रेण रसरश्मिभिः ततद पवित्रपद पवित्रपतयद्गामः पुनः। हाथ में अक्षत और पुष्प लेकर के भगवान गणेश जी का और लक्ष्मी नारायण भगवान का स्मरण करेंगे। चावल पुष्प लेकर के गणेश भगवान और लक्ष्मी नारायण भगवान का ध्यान करेंगे। लंबोदरो शिशुमुखो कपिलो गजाश्च धूम्रध्वजोर्गणपतिर्विकटैकदन्त मातङ्गकर्णकविनायक विघ्ननाश हे भालचन्द्र मम पुष्पचयं गृहाण शशाङ्खचक्रं सकीर्तितकुण्डलं सपेतवस्त्रं सरसिरुहेक्षणं नमामि विष्णुं शिरसा चतुर्भुजम्। ॐ विष्णवे नमः, विष्णवे नमः, विष्णवे नमः। ध्यानं समर्पयामि। सामने छोड़ दीजिए लक्ष्मी नारायण भगवान का ध्यान करके। चलो न्यास कराइए बिना माइक से। चलिए अब सब लोग हवन प्रारंभ करेंगे। ओम गं गणपतये स्वाहा। अंबायै स्वाहा। अंबालिकायै स्वाहा। अपां पतये वरुणाय स्वाहा। स्वाहा। ओम श्री सूर्यान्नवग्रह देवताभ्यः स्वाहा। स्वाहा। प्रारभ्यताम। चलो बोलो। हरि ओम मा इदं विष्णुविचक्रमे देधानि दधे पदं मा समूढमस्य पागुंसुरे स्वाहा। स्वाहाय स्वाहा स्वाहा। ओम कवीन्द्राय स्वाहा स्वाहा। ओम दक्षिणाय स्वाहा स्वाहा। ओम सोमपाय स्वाहा स्वाहा। अमृतपाय स्वाहा स्वाहा। सोमाय स्वाहा स्वाहा। ओम स्वाहा स्वाहा। शक्तमाय स्वाहा स्वाहा। शरणाय स्वाहा स्वाहा। स्वाहा स्वाहा। सतगंधाय स्वाहा स्वाहा। हर्याय स्वाहा स्वाहा। तत्त्वतां स्वाहा स्वाहा। ओम शिवाय स्वाहा स्वाहा। दाक्षिणे स्वाहा स्वाहा। कान्ताय स्वाहा स्वाहा। ओम विक्रमाय स्वाहा स्वाहा। ओम निधये स्वाहा स्वाहा। आनंदात्मने स्वाहा स्वाहा। ओम महोदयाय स्वाहा स्वाहा। ओम स्वाहा स्वाहा। ओम स्वाहा स्वाहा। आर्याय स्वाहा स्वाहा। स्वाभ्याय स्वाहा स्वाहा। मित्राय स्वाहा स्वाहा। प्रमोदनाय स्वाहा स्वाहा। ओम आनंदाय स्वाहा स्वाहा। आनंदाय स्वाहा स्वाहा। आनंदाय स्वाहा स्वाहा। सत्यधर्माय स्वाहा स्वाहा। त्रिविक्रमाय स्वाहा स्वाहा। कपिलाचार्याय स्वाहा स्वाहा। कृतज्ञाय स्वाहा स्वाहा। पदय स्वाहा स्वाहा। पदाय स्वाहा स्वाहा। सच्छाय स्वाहा स्वाहा। महादृंगाय स्वाहा स्वाहा। कृते स्वाहा स्वाहा। महावराहयाय स्वाहा स्वाहा। गोविंदाय स्वाहा स्वाहा। खेड़ाय स्वाहा स्वाहा। कनकांगिने स्वाहा स्वाहा। भुजाय स्वाहा स्वाहा। हिराय स्वाहा स्वाहा। सहनाय स्वाहा स्वाहा। गुप्ताय स्वाहा स्वाहा। ओम चक्रगदाधराय स्वाहा स्वाहा। ओम मेधते स्वाहा स्वाहा। अंगाय स्वाहा स्वाहा। अजिताय स्वाहा स्वाहा। कृष्णाय स्वाहा स्वाहा। स्वाहा स्वाहा। अजिताय स्वाहा स्वाहा। अरुणाय स्वाहा स्वाहा। स्वाहा स्वाहा स्वाहा। अरुणाय स्वाहा स्वाहा। पुष्पकराक्षाय स्वाहा स्वाहा। महामनदे स्वाहा स्वाहा। महाभगवते स्वाहा स्वाहा। भग्ने स्वाहा स्वाहा। आनंदिने स्वाहा स्वाहा। मालिने स्वाहा स्वाहा। आयुधाय स्वाहा स्वाहा। आदित्याय स्वाहा स्वाहा। ज्योतिर्दात्याय स्वाहा स्वाहा। नारायणवे स्वाहा स्वाहा। गजे सत्यमाय स्वाहा स्वाहा। धन्वने स्वाहा स्वाहा। खड्गपर्दवे स्वाहा स्वाहा। दारुणाय स्वाहा स्वाहा। दविर्णपदाय स्वाहा स्वाहा। विष्णुपदे स्वाहा स्वाहा। दुर्गस्याय स्वाहा स्वाहा। वाचस्पतियोजन्याय स्वाहा स्वाहा। सामने स्वाहा स्वाहा। दामगाय स्वाहा स्वाहा। सामने स्वाहा स्वाहा। निवरणाय स्वाहा स्वाहा। खजाय स्वाहा स्वाहा। भिगजय स्वाहा स्वाहा। कन्याकृते स्वाहा स्वाहा। समाय स्वाहा स्वाहा। आनंदाय स्वाहा स्वाहा। निष्ठाय स्वाहा स्वाहा। आनंदाय स्वाहा स्वाहा। परायणाय स्वाहा स्वाहा। सांगाय स्वाहा स्वाहा। शांतिदाय स्वाहा स्वाहा। स्वाहा स्वाहा। धात्रे स्वाहा स्वाहा रक्षाय स्वाहा स्वाहा भृगुर्याय स्वाहा स्वाहा अनिर्वर्तने स्वाहा स्वाहा आत्मने स्वाहा स्वाहा धात्रे स्वाहा स्वाहा कृते स्वाहा स्वाहा शिवाय स्वाहा स्वाहा ॐ त्रिवक्षति स्वाहा स्वाहा त्रिवाताय स्वाहा स्वाहा श्रीपते स्वाहा स्वाहा श्रीमताय स्वाहा स्वाहा ॐ त्रिदाय स्वाहा स्वाहा श्रीयाय स्वाहा स्वाहा श्रीनिवासाय स्वाहा स्वाहा श्रीनिधये स्वाहा स्वाहा भावनाय स्वाहा स्वाहा श्रीधराय स्वाहा स्वाहा श्रीकराय स्वाहा स्वाहा श्रेयसे स्वाहा स्वाहा श्रीमते स्वाहा स्वाहा लोकत्रषाय स्वाहा स्वाहा रक्षाय स्वाहा स्वाहा गंगाय स्वाहा स्वाहा सदानंदाय स्वाहा स्वाहा नंदिने स्वाहा स्वाहा ज्योतिर्गेश्वराय स्वाहा स्वाहा आत्मने स्वाहा स्वाहा आत्मने स्वाहा स्वाहा तै स्वाहा स्वाहा सुंदर्याय स्वाहा स्वाहा शरणाय स्वाहा स्वाहा शुद्धे स्वाहा स्वाहा वेदाय स्वाहा स्वाहा शुद्धिराय स्वाहा स्वाहा भूताय स्वाहा स्वाहा भूषणाय स्वाहा स्वाहा भूताय स्वाहा स्वाहा लोकाय स्वाहा स्वाहा लोकनाथनाय स्वाहा स्वाहा निर्मदे स्वाहा स्वाहा मर्जिताय स्वाहा स्वाहा कुंभाय स्वाहा स्वाहा शुद्धात्मने स्वाहा स्वाहा शोधनाय स्वाहा स्वाहा अनिरुद्धाय स्वाहा स्वाहा ओम अत्पृथाय स्वाहा स्वाहा सत्मनाय स्वाहा स्वाहा विक्रमाय स्वाहा स्वाहा कालने विघ्ने स्वाहा स्वाहा विराय स्वाहा स्वाहा ओम शौरय स्वाहा स्वाहा दुर्जनेश्वराय स्वाहा स्वाहा ओम लोकात्मने स्वाहा स्वाहा ओम त्रिलोकेताय स्वाहा स्वाहा ओम केतवाय स्वाहा स्वाहा ओम केतिधने स्वाहा स्वाहा ओम हरय स्वाहा स्वाहा रामदेवाय स्वाहा स्वाहा रामबलाय स्वाहा स्वाहा कामिने स्वाहा स्वाहा कांताय स्वाहा स्वाहा रागमाय स्वाहा स्वाहा सुते स्वाहा स्वाहा सर्वे स्वाहा स्वाहा शिराय स्वाहा स्वाहा अनंताय स्वाहा स्वाहा धनंजयाय स्वाहा स्वाहा ब्रह्मणांडाय स्वाहा स्वाहा ब्रह्मकृते स्वाहा स्वाहा ब्रह्मणे स्वाहा स्वाहा ब्रह्माणे स्वाहा स्वाहा ब्रह्म प्रवर्धनाय स्वाहा स्वाहा ब्रह्मविदे स्वाहा स्वाहा ब्रह्मणाय स्वाहा स्वाहा ब्रह्मणे स्वाहा स्वाहा ब्रह्मज्ञाय स्वाहा स्वाहा प्रियाय स्वाहा स्वाहा महाक्रमाय स्वाहा स्वाहा महाकर्मणे स्वाहा स्वाहा महातेजते स्वाहा स्वाहा महावरकाय स्वाहा स्वाहा महाकृतवे स्वाहा स्वाहा महाजनुने स्वाहा स्वाहा महायज्ञाय स्वाहा स्वाहा महाविघे स्वाहा स्वाहा सतव्याय स्वाहा स्वाहा सत्त्वप्रियाय स्वाहा स्वाहा स्तोत्राय स्वाहा स्वाहा स्तुतये स्वाहा स्वाहा स्तोत्रे स्वाहा स्वाहा प्रियाय स्वाहा स्वाहा ओम पूर्णाय स्वाहा स्वाहा ओम पूर्णतये स्वाहा स्वाहा ओम पूर्णाय स्वाहा स्वाहा ओम पूर्णकृतये स्वाहा स्वाहा ओम मनामयाय स्वाहा स्वाहा ओम मनोजव्याय स्वाहा स्वाहा ओम तीर्थकराय स्वाहा स्वाहा वधोरेतसे स्वाहा स्वाहा ओम वधोप्रदाय स्वाहा स्वाहा वधोप्रदाय स्वाहा स्वाहा वासुदेवाय स्वाहा स्वाहा ओम पतवे स्वाहा स्वाहा ओम पदोपनिषे स्वाहा स्वाहा ओम हवेदे स्वाहा स्वाहा सत्कृतये स्वाहा स्वाहा सत्कृतये स्वाहा स्वाहा ओम सत्याय स्वाहा स्वाहा सद्भूताय स्वाहा स्वाहा ओम सत्परायणाय स्वाहा स्वाहा ओम दुर्सेनाय स्वाहा स्वाहा दुष्टराय स्वाहा स्वाहा कृष्णाय स्वाहा स्वाहा ओम जीवात्माय स्वाहा स्वाहा भूतवासाय स्वाहा स्वाहा वासुदेवाय स्वाहा स्वाहा वासुल्याय स्वाहा स्वाहा मनलाय स्वाहा स्वाहा सर्वधने स्वाहा स्वाहा सर्वदाय स्वाहा। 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 ओम दप्ताय स्वाहा। स्वाहा। ओम धरधराय स्वाहा। स्वाहा। ओम अपराजिताय स्वाहा। स्वाहा। ओम विष्णुमूर्तये स्वाहा। स्वाहा। ओम महामूर्तये स्वाहा। स्वाहा। सप्तमूर्तये स्वाहा। स्वाहा। मूर्तमतये स्वाहा। स्वाहा। ओम अनेकमूर्तये स्वाहा। स्वाहा। ओम अव्यक्ताय स्वाहा। स्वाहा। ओम तत्मूर्तये स्वाहा। स्वाहा। ओम धारणाय स्वाहा। स्वाहा। ओम एकस्मै स्वाहा। स्वाहा। ओम एकाय स्वाहा। स्वाहा। ओम शिवाय स्वाहा। स्वाहा। ओम काय स्वाहा। स्वाहा। ओम कास्मै स्वाहा। स्वाहा। ओम यस्मै स्वाहा। स्वाहा। ओम तस्मै स्वाहा। स्वाहा। पदात्माय स्वाहा। स्वाहा। ओम लोकबन्धवे स्वाहा। स्वाहा। ओम लोकनाथाय स्वाहा। स्वाहा। ओम माधवाय स्वाहा। स्वाहा। भक्तवत्सलाय स्वाहा। स्वाहा। सुवर्णवराय स्वाहा। स्वाहा। ओम हेमांगाय स्वाहा। स्वाहा। ओम करांगाय स्वाहा। स्वाहा। ओम चंदनादने स्वाहा। स्वाहा। ओम रत्ने स्वाहा। स्वाहा। कृष्णाय स्वाहा। स्वाहा। कन्याय स्वाहा। स्वाहा। दासदे स्वाहा। स्वाहा। जलाय स्वाहा। स्वाहा। जलाय स्वाहा। स्वाहा। ओम मानिने स्वाहा। स्वाहा। मानदाय स्वाहा। स्वाहा। मान्याय स्वाहा। स्वाहा। लोकवासने स्वाहा। स्वाहा। लोकसे स्वाहा। स्वाहा। लोकसे स्वाहा। स्वाहा। लोकदयाय स्वाहा। स्वाहा। ओम तत्मित्रे स्वाहा। स्वाहा। धराधराय स्वाहा। स्वाहा। जयवृखाय स्वाहा। स्वाहा। धराय स्वाहा। स्वाहा। भूतावराय स्वाहा। स्वाहा। प्रग्रहाय स्वाहा। स्वाहा। प्रग्रहाय स्वाहा। स्वाहा। चक्राय स्वाहा। स्वाहा। भृंगाय स्वाहा। स्वाहा। ओम गदाग्रजाय स्वाहा। स्वाहा। ओम चतुर्मूर्तये स्वाहा। स्वाहा। चतुर्बाहवे स्वाहा। स्वाहा। चतुर्बृहाय स्वाहा। स्वाहा। चतुर्गतये स्वाहा। स्वाहा। ओम चतुरात्मने स्वाहा। स्वाहा। ओम चतुर्भार्वाय स्वाहा। स्वाहा। ओम चतुर्वेदने स्वाहा। स्वाहा। ओम एकपदे स्वाहा। स्वाहा। ओम समावर्ताय स्वाहा। स्वाहा। ओम अनिवृत्तात्मने स्वाहा। स्वाहा। ओम सर्जाय स्वाहा। स्वाहा। धृत्क्रमाय स्वाहा। स्वाहा। दुर्लभाय स्वाहा। स्वाहा। दुर्गमाय स्वाहा। स्वाहा। दुर्गायै स्वाहा। स्वाहा। दुरावाताय स्वाहा। स्वाहा। दुराघ्ने स्वाहा। स्वाहा। भांगाय स्वाहा। स्वाहा। ओम लोकसागरांगाय स्वाहा। स्वाहा। ओम तुधसने स्वाहा। स्वाहा। ओम दंतवर्धनाय स्वाहा। स्वाहा। ओम दंतकर्मणे स्वाहा। स्वाहा। ओम महाकर्मणे स्वाहा। स्वाहा। कृतकर्मणे स्वाहा। स्वाहा। ओम कृताकमाय स्वाहा। स्वाहा। ओम मद्भावाय स्वाहा। स्वाहा। ओम सुंदराय स्वाहा। स्वाहा। ओम सुंदराय स्वाहा। स्वाहा। रत्नाभाय स्वाहा। स्वाहा। सुलोचनाय स्वाहा। स्वाहा। वर्गाय स्वाहा। स्वाहा। वाचस्नाय स्वाहा। स्वाहा। ओम सिंगड़े स्वाहा। स्वाहा। अनंताय स्वाहा। स्वाहा। वचने स्वाहा। स्वाहा। सर्वने स्वाहा। स्वाहा। क्षोभ्याय स्वाहा। स्वाहा। सर्वागेश्वराय स्वाहा। स्वाहा। महाहृदयाय स्वाहा। स्वाहा। महागंधकाय स्वाहा। स्वाहा। महाभूतनाय स्वाहा। स्वाहा। महानिधय स्वाहा। स्वाहा। कमुदानिधय स्वाहा। स्वाहा। कमुदाय स्वाहा। स्वाहा। सुंदराय स्वाहा। स्वाहा। कंदाय स्वाहा। स्वाहा। पर्जन्याय स्वाहा। स्वाहा। पावनाय स्वाहा। स्वाहा। नीलाय स्वाहा। स्वाहा। दाताय स्वाहा। स्वाहा। अमृतभूषे स्वाहा। स्वाहा। ओम सर्वज्ञाय स्वाहा। स्वाहा। भूतमुखाय स्वाहा। स्वाहा। सुलभाय स्वाहा। स्वाहा। सुप्रदाय स्वाहा। स्वाहा। सिद्ध्याय स्वाहा। स्वाहा। चतुर्दय स्वाहा। स्वाहा। चतुर्थापनाय स्वाहा। स्वाहा। क्रोधाय स्वाहा। स्वाहा। सुंबराय स्वाहा। स्वाहा। तस्थाय स्वाहा। स्वाहा। अरुणसुताय स्वाहा। स्वाहा। दीर्घे स्वाहा। स्वाहा। सप्तजयाय स्वाहा। स्वाहा। सप्तसदे स्वाहा। स्वाहा। ओम सप्तवाहनाय स्वाहा। स्वाहा। मूर्तये स्वाहा। स्वाहा। मेघाय स्वाहा। स्वाहा। अनंताय स्वाहा। स्वाहा। भयकृते स्वाहा। स्वाहा। भयनाय स्वाहा। स्वाहा। वर्णवे स्वाहा। स्वाहा। भयते स्वाहा। स्वाहा। कृताय स्वाहा। स्वाहा। मिथुलाय स्वाहा। स्वाहा। गुणभृते स्वाहा। स्वाहा। निर्गुणाय स्वाहा। स्वाहा। महते स्वाहा। स्वाहा। कृताय स्वाहा। स्वाहा। महते स्वाहा। स्वाहा। स्वकृताय स्वाहा। स्वाहा। सत्याय स्वाहा। स्वाहा। रंगवंताय स्वाहा। स्वाहा। वर्धनाय स्वाहा। स्वाहा। भारभृते स्वाहा। स्वाहा। कृताय स्वाहा। स्वाहा। योगिने स्वाहा। स्वाहा। योगिताय स्वाहा। स्वाहा। सर्वकामदाय स्वाहा। स्वाहा। आत्माय स्वाहा। स्वाहा। वर्णाय स्वाहा। स्वाहा। श्यामाय स्वाहा। स्वाहा। वर्णाय स्वाहा। स्वाहा। वायुवाहनाय स्वाहा। स्वाहा। धनुर्धराय स्वाहा। स्वाहा। धनुर्वेदाय स्वाहा। स्वाहा। दण्डाय स्वाहा। स्वाहा। मित्रे स्वाहा। स्वाहा। ओम दमाय स्वाहा। स्वाहा अपराजिता स्वाहा स्वाहा सर्वतः स्वाहा स्वाहा महेन्द्र स्वाहा स्वाहा मनियमाय स्वाहा स्वाहा नियमाय स्वाहा स्वाहा सत्वते स्वाहा स्वाहा सात्विकाय स्वाहा स्वाहा सत्याय स्वाहा स्वाहा सतधर्मपरायणाय स्वाहा स्वाहा अभिप्रयाय स्वाहा स्वाहा प्रिया हर्याय स्वाहा स्वाहा हर्याय स्वाहा स्वाहा प्रियकृते स्वाहा स्वाहा कृतवर्धनाय स्वाहा स्वाहा प्रियासंगतये स्वाहा स्वाहा ज्योतिषे स्वाहा स्वाहा रुचये स्वाहा स्वाहा भुजे स्वाहा स्वाहा विभे स्वाहा स्वाहा द्रव्ये स्वाहा स्वाहा विरोचनाय स्वाहा स्वाहा सूर्याय स्वाहा स्वाहा सावित्रे स्वाहा स्वाहा ओम अग्निवर्णाय स्वाहा स्वाहा ओम रविलोचनाय स्वाहा स्वाहा ओम अनंताय स्वाहा स्वाहा भुजे स्वाहा स्वाहा भोक्त्रे स्वाहा स्वाहा जुगदाय स्वाहा स्वाहा ओम नेकजाय स्वाहा स्वाहा ओम अग्रजाय स्वाहा स्वाहा ओम सदामष्टाय स्वाहा स्वाहा ओम लोकाधिष्ठनाय स्वाहा स्वाहा ओम अद्भूतनाय स्वाहा स्वाहा ओम सनातनाय स्वाहा स्वाहा ओम सनात्माय स्वाहा स्वाहा ओम कपिलाय स्वाहा स्वाहा ओम कपये स्वाहा स्वाहा ओम अप्याय स्वाहा स्वाहा ओम विक्रमणे स्वाहा स्वाहा ओम ऊर्जितानाय स्वाहा स्वाहा सप्तताय स्वाहा स्वाहा सप्ततः स्वाहा स्वाहा सतीराय स्वाहा स्वाहा सर्वरिकाय स्वाहा स्वाहा विक्रमाय स्वाहा स्वाहा ओम पेतलाय स्वाहा स्वाहा छाय स्वाहा स्वाहा ओम दक्षिणाय स्वाहा स्वाहा ओम छमिडाय स्वाहा स्वाहा ओम पराय स्वाहा स्वाहा ओम दत्ताय स्वाहा स्वाहा ओम भेदभाय स्वाहा स्वाहा ओम वर्तकाय स्वाहा स्वाहा ओम मंत्रणाय स्वाहा स्वाहा ओम दत्तकृतने स्वाहा स्वाहा ओम पुरणाय स्वाहा स्वाहा ओम दुस्वप्नाय स्वाहा स्वाहा कृष्णे स्वाहा स्वाहा ओम रक्षणाय स्वाहा स्वाहा ओम सद्भ्यो स्वाहा स्वाहा ओम जीवनाय स्वाहा स्वाहा ओम पर्वताय स्वाहा स्वाहा अनंतरूपाय स्वाहा स्वाहा ओम अनंतजिताय स्वाहा स्वाहा ओम चिद्वन्ने स्वाहा स्वाहा भयाभ्याय स्वाहा स्वाहा चतुरस्त्राय स्वाहा स्वाहा गंभीरात्मने स्वाहा स्वाहा सीताय स्वाहा स्वाहा व्याधिताय स्वाहा स्वाहा सीताय स्वाहा स्वाहा अनादय स्वाहा स्वाहा सर्वय स्वाहा स्वाहा लक्ष्मय स्वाहा स्वाहा वीराय स्वाहा स्वाहा जंगदाय स्वाहा स्वाहा जननाय स्वाहा स्वाहा दागुणे स्वाहा स्वाहा भीमाय स्वाहा स्वाहा भीम पराक्रमाय स्वाहा स्वाहा पराशराय स्वाहा स्वाहा ओम धात्रे स्वाहा स्वाहा ओम पुष्पसहाय स्वाहा स्वाहा जागराय स्वाहा स्वाहा वर्धकाय स्वाहा स्वाहा चतुर्थाय स्वाहा स्वाहा ओम प्राणाय स्वाहा स्वाहा ओम प्रमणाय स्वाहा ओम पाणाय स्वाहा स्वाहा ओम प्रमाणाय स्वाहा स्वाहा ओम प्रणलाय स्वाहा स्वाहा ओम प्राणहृदय स्वाहा स्वाहा ओम प्राणजीवनाय स्वाहा स्वाहा ओम तत्वाय स्वाहा स्वाहा ओम तत्वविदे स्वाहा स्वाहा ओम एकात्मने स्वाहा स्वाहा ओम जन्म मृत्यु जराक्तिकाय स्वाहा स्वाहा ओम भूर्भुवस्वरे स्वाहा स्वाहा ओम ताराय स्वाहा स्वाहा ओम सावित्रे स्वाहा स्वाहा ओम प्रवतात्महाय स्वाहा स्वाहा ओम यज्ञाय स्वाहा स्वाहा ओम यज्ञपदाय स्वाहा स्वाहा ओम जवाने स्वाहा स्वाहा ओम यज्ञाय स्वाहा स्वाहा यज्ञवाहनाय स्वाहा स्वाहा यज्ञभृते स्वाहा स्वाहा यज्ञकृते स्वाहा स्वाहा ओम यज्ञने स्वाहा स्वाहा ओम यज्ञभुजे स्वाहा स्वाहा ओम यज्ञसाधनाय स्वाहा स्वाहा ओम यज्ञानकृते स्वाहा स्वाहा ओम यज्ञगुह्याय स्वाहा स्वाहा ओम मन्याय स्वाहा स्वाहा ओम अन्नदाय स्वाहा स्वाहा ओम आत्मने स्वाहा स्वाहा ओम सुवंदिताय स्वाहा स्वाहा ओम वैखानाय स्वाहा स्वाहा ओम सामग्नाय स्वाहा स्वाहा ओम देवकी नंदनाय स्वाहा स्वाहा ओम त्रिटय स्वाहा स्वाहा ओम चित्ताय स्वाहा स्वाहा ओम पापनादाय स्वाहा स्वाहा ओम संहृदय स्वाहा स्वाहा ओम नंदग्नय स्वाहा स्वाहा ओम चक्रणय स्वाहा स्वाहा ओम साधुनय स्वाहा स्वाहा ओम गदाधराय स्वाहा स्वाहा ओम सांगप्राय स्वाहा स्वाहा अक्षोभ्याय स्वाहा स्वाहा ओम सर्वप्रहणधाय स्वाहा स्वाहा ओम मिदां विश्वचक्रमे धानि दधे पदम तमोढमतपाघं सुरे स्वाहा ओम नारायणाय स्वाहा। स्वाहा। हेलो। सभी जजमान बंधु सावधाना भवन्तु। और एक बार ध्यान दीजिएगा कि आहुति छोड़ते वक्त स्वाहा आप सभी को बोलना भी है। स्वा कहने से भगवान अग्नि का मुख खुलता है और हा पर बंद हो जाता है। तो उसी के मिड में स्वाहा बोल करके हम लोग जब छोड़ते हैं अग्नि भगवान में हवन, तब वो हम नारायण जी साक्षात लेते हैं। स्वाहा, स्वा से अग्नि भगवान का मुख खुलता है और हा से बंद होता है। तो आप सभी लोग ध्यान देंगे कि आहुति छोड़ते वक्त स्वाहा चैंटिंग जरूर करनी है। प्रेम से बोलिए लक्ष्मी नारायण भगवान की जय हो। अम्यदां विष्णुविचक्रमे दधे पदं समूढं शपागुं सुरेश स्वाहा। ॐ नारायणाय स्वाहा। हरि ओम मातः तदेरघापुरघः सहस्राक्षः सहस्रपादः नारायणाय स्वाहा। पुरुष एवेदगं सर्वं यद्भूतं यद्भाव्यं मा भूतामृतद्वशेषानो यदन्नेनातिरोहति। नारायणाय स्वाहा। एतावानत महिमातो जायास्य पूरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि नारायणाय स्वाहा। पादो पादोऽस्येह भवत् पुनः ततो विघ्नं विक्रामतासनानसने अभि नारायणाय स्वाहा। विराट जायत विराजो अधिपूरुषः स जातो अतरित तपसा भूमिमधो पुरः। नारायणाय स्वाहा। तस्मात् जिज्ञासर्वहुतः संवृतं बृहदाजं पशोस्ताशग्रेवायव्या नारण्या ग्राम्याशये नारायणाय स्वाहा। तस्मात् सर्वहुतरिचः सामानि जगिरे छन्दागुंसि जगिरे तस्मात् यजुस्तस्मात् जायत। नारायणाय स्वाहा। तस्मात् स्वा अजायन्त एके चोभयादतः गाभो हजगिरे तस्मात् तस्मात् जाता अजावयः। नारायणाय स्वाहा। तस्मात् प्रोक्षन् पुरुषं जातमृतः तेन देवा अयजन्त साध्यारिकयशये नारायणाय स्वाहा। मुखं किमस्यासीत् किं बाहु किमूरुपादा उच्येते। नारायणाय स्वाहा। मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य पद्भ्यां सूत्रो अजायत। नारायणाय स्वाहा। ॐ चन्द्रमा मनसो जातकशोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत। नारायणाय स्वाहा। ॐ श्रोत्रा तथा लोकानकल्पयन्। नारायणाय स्वाहा। पुरुषेण हविषा देवाजपदं पदं वसन्तो स्यासीदाजं ग्रीष्मैद्वः शरद्धभिः। ॐ नारायणाय स्वाहा। ॐ सप्तास्यासन् परितः श्रीः सप्तसमितः कृताः देवा जग्यन्तं तन्वाना अवधान पुरुषं पदं मा नारायणाय स्वाहा। ॐ जिघ्नेन जगमयं तदेवास्थानि धर्माणि प्रथमान्यासन्न देहनागं महिमानः सजन्द्र प्रभुर्भि साध्याः सन्ति देवाः। नारायणाय स्वाहा। ॐ पितां विष्णुविचक्रमे ते धानि दधे पदं मा समूढमस्य पागुं सुरे स्वाहा। ॐ नारायणाय स्वाहा। हरि ओम मा सहस्रदीर्घः पुरुषः सहस्राक्षः सहस्रपादः सभूमिगुं सर्वतस्पृवातकृष्णदशाङ्गुलं मा नारायणाय स्वाहा। ॐ पुरुष वेदगुं सर्वं यद्भूतं यच्च भाव्यं मा उतामृतदेशानो यदन्नेनातिरोहति। ॐ नारायणाय स्वाहा। एतामानस्य महिमातो जायाश्च पूरुषः पादोश्च विश्वा भूतानि त्रिपादस्यामृतं दिवि। नारायणाय स्वाहा। त्रिपादुर्भौ पुरुषः पादोसेह भवत् पुनः ततो विभं विग्रामशासनानसने अभि। नारायणाय स्वाहा। ततो विराट जायत विराजो अधिपूरुषः स जातो अत्यर्च तपश्चात् भूमिमतो पुरः। नारायणाय स्वाहा। तस्मात् ज्ञा सर्वहुतः संवृधं बृहदाजं पशोस्ताचक्रे वाजव्यान्नारण्य। याम्याश्चरे नारायणाय स्वाहा। तस्मात् ज्ञाः सर्वभूतऋचः सामान्य जगिरे छन्दागुंस्य जगिरे तस्मात् यजुस्तस्मादजायत नारायणाय स्वाहा। तस्मात् अजायन्त एके चोभयाजतः गावो हजगिरे तस्मात् तस्मात् जाता अजावयः नारायणाय स्वाहा। तञ्जज्ञाम्बरर्घिप्रोक्षान् तेन देवा अयजन्त साध्यारिखयचरे नारायणाय स्वाहा। यत्पुरुषं व्यददुः कतिधाभ्यकल्पयन्न मुखं किमस्यासीत् किं बाहु किमोरुपादा उच्येते नारायणाय स्वाहा। मणोस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु ततः वैस्यः पद्भ्यां सूत्रो अजायत नारायणाय स्वाहा। चन्द्रमा मनसो जातकक्षोः सूर्यो अजायत श्रोत्राद् वायुश्च प्राणश्च मुखादरिरजायत नारायणाय स्वाहा। नाभ्यायासेदन्तरिक्षगुंसेषौ द्यौः समवर्तत पद्भ्यां भूमृद्धिसः श्रोत्रात् तथा लोकान् अकल्पयन् नारायणाय स्वाहा। यत्पुरुषेण हविषा देवा चन्द्रवतं पतं पसन्तो स्यासेदाज्यं ग्रीष्मैद्मः शरद्भिः नारायणाय स्वाहा। सप्तास्यासन् परिदयश्रीः सप्त समिदः कृताः देवा जगदन्तन्वाना अवध्नान् पुरुषं पदं नारायणाय स्वाहा। चन्द्रेण चन्द्रमय जन्त देवास्थानि धर्माणि प्रथमान्यासन्नः देहनाकं महिमानः सचन्द्र पूर्वे साध्याः सन्ति देवाः नारायणाय स्वाहा। इदं विष्णुविचक्रमे त्रेधानि दधे पदं समूढमस्य पागुं सुरे स्वाहा नारायणाय स्वाहा। ॐ सहस्रदेरखा पुरुषः सहस्राक्षः सहस्रपातः स भूमिगुं सर्वतस्मृत्वात्यतिष्ठदसाङ्गुलं नारायणाय स्वाहा। पुरुष एवेदगुं सर्वं भूतं उतामृतत्वशेषानो जदन्ने नातिरोहते नारायणाय स्वाहा। एतावानस्य महिमा तो जायाश्च पुरुषः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे नारायणाय स्वाहा। पादोद्भवदैर्पुरुषः पादोस्येह भवत् पुनः ततो विख्वं विक्रामशासनान् न तने अभे ततो विराट नारायणाय स्वाहा। ततो विराट जायत विराजो अधिपुरुषः स जातो अत्यर्चत पश्चात् भूमिमथो पुरः ना सजातो नारायणाय स्वाहा। तस्मात् सर्वभूतः संवृतं बृहदाजं पदोस्ताचक्रे वायव्या नारायण्या ग्राम्यास्य ते नारायणाय स्वाहा। तस्मात् सर्वभूतरिचः सामान्य जगिरे छन्दागुंसि जगिरे तस्मात् जजु तस्मात् जायत नारायणाय स्वाहा। तस्मात् स्वा अजायन्त देके चोभया ददः गाहो हजगिरे तस्मात् तस्मात् जाता अजावयः नारायणाय स्वाहा। तञ्जज्ञाम्बहरिखिप्रोक्षं पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिखयश्च ते नारायणाय स्वाहा। यत्पुरुषं व्यददुः पदिधाभ्यकल्पयन्न मुखं किमस्यासीत् किं बाहु किमोरुपादा उच्येते नारायणाय स्वाहा। ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु ततः वैस्यः पद्भ्यां सूत्रो अजायत नारायणाय स्वाहा। चन्द्रमा मनसो जातकक्षोः सूर्यो अजायत श्रोताद्वायुष प्राणश मुखार्धनिरजायत नारायणाय स्वाहा। स्वाहा। ॐ नाभ्या आसीदन्तरिक्षगुं शेषौ द्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रान् तथा लोकान् अकल्पयन् नारायणाय स्वाहा। यत्पुरुषेण हविषा देवा यज्ञमतान् पतं वसन्तोऽस्यासीदाज्यं ग्रीष्मैद्मः शरद्भिः नारायणाय स्वाहा। ॐ सप्तास्यासान् परिधाद्रिः सप्तसमिधः कृताः देवाय यज्ञान्तान्वानावधान् पुरुषं पशुं नारायणाय स्वाहा। जत्नेन जत्नमयजन्त देवास्थानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सचन्त्र यत्र पूर्वे साध्याः सन्ति देवाः नारायणाय स्वाहा। ॐ विष्णुर्विचक्रमे धानि दधे पदं समूढमस्य पागुं सुरे स्वाहा नारायणाय स्वाहा। हरिः ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपातः स भूमिगुं सर्वतस्मृतवात्यतिष्ठदशाङ्गुलं नारायणाय स्वाहा। पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं मा उतामृतत्वशेषानो यदन्येनातिरोहते नारायणाय स्वाहा। एतावानस्य महिमातो जायास्य पुरुषः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे नारायणाय स्वाहा। त्रिपादोर्ध्व उदयत् पुरुषः पादोस्येह भवत् पुनः ततो विख्वं विक्रामत्सासनानसने अभि नारायणाय स्वाहा। विराट जायत विराजो अधिपुरुषः स जातो अत्यर्च तत्पश्चात् भूमिमथो पुरः नारायणाय स्वाहा। तस्मात् सर्वभूतः संपृतं पृखदाज्यं पशुस्तास्य करे वायव्यानारण्या ग्राम्यास्य ये नारायणाय स्वाहा। तस्मात् क्या सर्वभूतर्चः सामानि जगिरे छन्दा गुंसि जगिरे तस्मात् यजु तस्मात् अजायत नारायणाय स्वाहा। तस्मात् स्वा अजायन्त एके चोभयादतः गाभो हजगिरे तस्मात् तस्मात् जाता अजावयः नारायणाय स्वाहा। तं यज्ञं बर्हिः प्रोच्छन् पुरुषं जातमकृतः तेन देवा अयजन्त साध्यारिखयस्य स्वाहा। यत्पुरुषं ददतुः कतिधा व्यकल्पयान्न मुखं किं चासीत् किं बाहु किमोरु पादा उच्येते नारायणाय स्वाहा। ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरो तदस्य द्वैस्यः पद्भ्याङ्गं शूद्रो अजायत नारायणाय स्वाहा। चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोतान्वायुश्च प्राणस्य मुखादनिरजायत नारायणाय स्वाहा। नाभ्या आसीदन्तरिक्षगुं शेषणौ द्योः समर्वर्तत पद्भ्यां भूमृदिशः श्रोत्रान् तथा लोकान् अकल्पयन् नारायणाय स्वाहा। यत्पुरुषेण हविखा देवाय यज्ञमतं बतं वसन्तो स्यासीत् ग्रीष्म इद्वः शरद्धभिः नारायणाय स्वाहा। सप्तास्यासन् परिधस्त्रिः सप्तसमिधः कृताः देवाय यज्ञान्तान्वाना अवनान् पुरुषं पशुं नारायणाय स्वाहा। जज्ञमयजन्त देवास्थानि धर्माणि प्रथमान्यासन्न ते हनाकं महिमानः सचन्त्र पूर्वे साध्याः सन्ति देवाः नारायणाय स्वाहा। इदं विष्णुर्विचक्रमे धानि दधे पदं समूढमस्य पागुं सुरे स्वाहा नारायणाय स्वाहा। हेलो। ओम श्रीं ह्रीं ह्रीं कमले कमलालय प्रसीद प्रसीद श्रीं ह्रीं ह्रीं महालक्ष्मी नमः स्वाहा। ॐ हिरण्यवर्णां हरणीं सुवर्णरस्रसजां चन्द्रां हृणमयीं लक्ष्मीं जातवेदो मया वह महालक्ष्मी स्वाहा। जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयां गामस्वं पुरुषां महालक्ष्मी स्वाहा। अश्वपर्वारथमद्यां हस्तिनाद प्रमोदनेन्द्रियं देवीमुपहवये श्रियमादेवी महालक्ष्मी स्वाहा। काम सोस्मिता हिरण्यप्राकारां मात्रां ज्वलन्तीं तृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामयोपहवये श्रियं महालक्ष्मी स्वाहा। चन्द्रां प्रासां यदुदा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये लक्ष्मीर्मे नश्यतां तां भिडे। महालक्ष्मी स्वाहा। आदित्यवर्णे तपसोऽधिजातो वनस्पतिः विच्छोदबिल्वः तस्य फलानि तपसा नदन्दो मायान्तरायाश्च बाह्यात् लक्ष्मीः। महालक्ष्मी स्वाहा। उभयतु मां देवसखः कीर्तिश्यामया सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मि कीर्तिवृद्धिं ददातु मे। महालक्ष्मी स्वाहा। सत्यभासामलान्येषां लक्ष्मीं नाशयाम्यहमभूतिं समृद्धिं च सर्वान् मे गृहात्। महालक्ष्मी स्वाहा। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणं सर्वभूतानां तां यो बहवै श्रियम्। महालक्ष्मी स्वाहा। मनसा काममागो देवा च सत्यमसि मही महालक्ष्मी स्वाहा। कर्धमेन प्रजाभूता मयि सम्भव कर्धमा श्रियं वासे मे कुले मातरं पद्ममालिनीं। महालक्ष्मी स्वाहा। आपादर्यं जगधाने जगलीतावसमे गृहे च देवी मातरं श्रियं वासे मे कुले। महालक्ष्मी स्वाहा। आद्रामुसगर्भिं मङ्गलां पद्मालिनीं चन्द्रामृणमयीं लक्ष्मीं जावेदो महालक्ष्मी स्वाहा। आद्रां यशीं सुवर्णां हेममालिनीं सूर्यां मृण्मयीं लक्ष्मीं जातवेदो मया वह। महालक्ष्मी स्वाहा। मया वह जातवेदो लक्ष्मीमनपगामिनीं यस्याभिरेण प्रभूतं गावोदायोस्मान् विन्देयं पुरुषाणः। महालक्ष्मी स्वाहा। यस्त्रीभृतो भूतबाजुहिया जाजुमन्वां बन्धुदर्शं च श्रीकामादरदं जपेत्। महालक्ष्मी स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी स्वाहा। ॐ ह्रीं ह्रीं ज्वरणारस्रजां लक्ष्मीं जातवेदो मया वह। स्वाहा। तामया वह जातवेदो लक्ष्मीगामिनीं यस्यां श्रेयं विन्देयां कामस्वं पुरुषाणः। महालक्ष्मी स्वाहा। मध्यां हस्तिनाथा प्रमोदने श्रियं देवीमुपभवे महालक्ष्मी स्वाहा। श्रियं जलन्तें देवतां दर्पयन्तें पद्मे सदां पद्मवर्णां दामयोपभवे श्रियं महालक्ष्मी स्वाहा। चन्द्रां प्रभासां यशा ज्वलन्तीं श्रियं लोके देव उदारां तां पद्मनेमीं शरणं प्रपद्ये लक्ष्मीर्मे न तां तां दृढे महालक्ष्मी स्वाहा। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो विच्छोदबिल्वः तस्य फलानि तपसानन्दो मायान्तराया शिवायात लक्ष्मीः। महालक्ष्मी स्वाहा। उभयतु मां देवसखः कृतिश्यामयनाथः प्रादुर्भूतोऽस्मि दास्येऽस्मिन् कृतिवृद्धिं ददातु मे। महालक्ष्मी स्वाहा। शक्तिपासामलां ज्येष्ठां लक्ष्मीनास्यां भूतिं समृद्धिं च सर्वानुरुतमे गृहात्। महालक्ष्मी स्वाहा। धुराधर्षां नित्यपुष्टां करीषणीं स्वरिं सर्वभूतानां दामयोपहवै श्रियम्। महालक्ष्मी स्वाहा। मनसा कामवागूते बाजासत्यमसि वसो नाम रूपमन्दस्य मयि श्री सतामसा। महालक्ष्मी स्वाहा। भूता मयि श्रियं वासे मे कुले मातरं पद्मालिनीं। महालक्ष्मी स्वाहा। आपान्तु जगधाने जगलीलावसमे देवी मातरं श्रियं वासे मे कुले। महालक्ष्मी स्वाहा। आद्रां बोधकरणे पिङ्गलां पद्मालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मया वह। महालक्ष्मी स्वाहा। आद्रां यष्टीं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मया वह। महालक्ष्मी स्वाहा। तामया वह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽस्मान् विद्मेहं पुरुषाणः। महालक्ष्मी स्वाहा। शुचीभ्रतो भूतवाजुहिया जाजुमः सत्तं पञ्चदशं च श्रीकामदत्तं जपे। महालक्ष्मी स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीदा प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी स्वाहा। ओम हिरण्यवर्णां हरिणीं सवर्णारस्त्रजां चन्द्रां ब्रह्मैः लक्ष्मीं जातवेदो मया वह महालक्ष्मी स्वाहा। कामयावह जातवेदो लक्ष्मीं कामस्वं पुरुषाणः महालक्ष्मी स्वाहा। असुपूर्वां रथपद्यां हस्तिनादा प्रमोदयं श्रियं देवीमुपहवये श्रियमादेवीर्जुस्मदां महालक्ष्मी स्वाहा। कां हिरण्य प्राकारां मातान्तीं दृप्तां दर्पयन्तीं पद्मे सदां पद्मवर्णां तां योपहवये श्रियां महालक्ष्मी स्वाहा। चन्द्रां प्रभासां लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये लक्ष्मीनेन सदां दामिनीं महालक्ष्मी स्वाहा। आदित्यवर्णे तपसोऽधियातो वनस्पतिस्थो विज्योतबिल्वादस्य फलानि तपसा गन्धो मायान्तराया शिवाह्याद लक्ष्मी महालक्ष्मी स्वाहा। उपैतु मां देवसखा कृत्येषामयिनासा प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कृत्यमिद्धिं ददातु मे महालक्ष्मी स्वाहा। शक्तिपासामनां ज्येष्ठां लक्ष्मीदास्याम्यहं भूतिं समृद्धिं च सर्वानुत मे गृहात् महालक्ष्मी स्वाहा। गन्धद्वारां धुराधर्षां नित्यपुष्टां करीश्वरेश्वरीं सर्वभूतानां दामियोपहवये श्रियाम् महालक्ष्मी स्वाहा। मनसा कामो आकुतिं वाचा सत्यमसीमहि वसोनां रूपमन्दस्य मयि श्री स तामसा महालक्ष्मी स्वाहा। कर्दमेन प्रजाभूता मह्यं भव कर्दमाश्रियं वासय मे कुले मातरं पद्मालिनीं महालक्ष्मी स्वाहा। आपाद्रं सुगृहाणे जिगलिता वसु मे गृहे नीच देवी मातरं श्रियं वासय मे कुले महालक्ष्मी स्वाहा। यात्रां पुष्करणीं पिङ्गलां पद्ममालिनीं चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मयावह महालक्ष्मी स्वाहा। आद्रां यः कर्णीं यष्टीं सुवर्णां हें मालिनीं सूर्यां मृण्मयीं लक्ष्मीं जातवेदो मयावह महालक्ष्मी स्वाहा। तामयावह जातवेदो लक्ष्मीमन्मगामिनीं यस्यां हिरण्यं प्रभूतं गावूरासुस्वान् विन्देयं पुरुषाणहम् महालक्ष्मी स्वाहा। या शुचिप्रतो भूतमाजुहिया जाजमनुमहं सुक्तं पञ्चवर्षं च श्रीकामसप्तं जपेत्। महालक्ष्मी स्वाहा। ओम श्रीं ह्रीं श्रीं कमले कमलालय प्रसीदा प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी स्वाहा। ओम वर्णां हरिणीं सुवर्णादस्रजां चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मयावह महालक्ष्मी स्वाहा। कामयावह जातवेदो लक्ष्मीमन्मगामिनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषाणहम् महालक्ष्मी स्वाहा। असुपूर्वां रथमध्यां हस्तिनादा प्रमोदयं श्रियं देवीं भवये श्रियमादे भुजोस्मृतां महालक्ष्मी स्वाहा। कां सोस्मृतां हिरण्य प्राकारां माद्रां जलन्तीं दृप्तां दर्पयन्तीं पद्मे सदां पद्मवर्णां दाम्यो भवे श्रियं महालक्ष्मी स्वाहा। चन्द्रां प्रभासां यस्सा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये लक्ष्मीरेण स्वां दामिनीं महालक्ष्मी स्वाहा। आदित्यवर्णे तपसोऽधियातो वनस्पतिस्थो विच्छोदबिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायास्य बाह्यात् लक्ष्मी महालक्ष्मी स्वाहा। उपैतु मां देवशः कृत्तिश्यामणिनासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कृत्यविद्धिं ददातु मे महालक्ष्मी स्वाहा। शक्तिपासामलां ज्येष्ठां लक्ष्मीनास्याम्यहं भूतिं समृद्धिं च सर्वानुगुणै गृहात् महालक्ष्मी स्वाहा। गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीं ईश्वरीं सर्वभूतानां तामियोपहवये श्रियम् महालक्ष्मी स्वाहा। मनसः कामवागूतिं वाचा सत्यं श्रीमहि वसूनां रूपमन्दस्य मयि श्री स तामसः महालक्ष्मी स्वाहा। कर्धमेन प्रजाभूता मयि सम्भव कर्धमा श्रियं वासे मे कुले मातरं मालिनीं महालक्ष्मी स्वाहा। आपाद्र्यं धाने जगलिता वसमे गृहे माजय मे कुले महालक्ष्मी स्वाहा। आद्रां पुष्करणीं मोदे पिङ्गलां बलवालीं चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मयावह महालक्ष्मी स्वाहा। आद्रां व्याकरणीं यशें सुवर्णां मालिनीं सूर्यां मृण्मयीं लक्ष्मीं जातवेदो मयावह महालक्ष्मी स्वाहा। कामयावह जातवेदो लक्ष्मीं मन्मगामिनीं यस्यां हिरण्यं प्रभूतं गावोराशोऽस्मान् विन्देयं पुरुषाणाम् महालक्ष्मी स्वाहा। यः शुचिप्रतो भूतमाजुहिया जायमानं सुक्तं पंचरसं च श्रीकामसदसं जपेत् महालक्ष्मी स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालय प्रसीदा प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी स्वाहा। ॐ हिरण्यवरणां हरिणीं स्वर्णरस्त्रस्यां चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मयावह महालक्ष्मी स्वाहा। कामयावह जातवेदो लक्ष्मीमन्मगामिनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषाणहम् महालक्ष्मी स्वाहा। असुपूर्वां रथमध्यां हस्तिनादा प्रमोदयं श्रियं देवीमुपहवये श्रियमादे भुजस्मृतां महालक्ष्मी स्वाहा। कां सहस्रनाम प्राणारामाद्रां ज्वलन्तीं दृप्तां दर्पयन्तीं पद्मे सदां पद्मवर्णां तामियोपहवये श्रियम् महालक्ष्मी स्वाहा। चन्द्रां प्रभासां यस्सा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये लक्ष्मीर्नस्त्रां तां मिळे। महालक्ष्मी स्वाहा। आदित्यवर्णे तपसोऽधियातो वनस्पतिस्थो वृक्षोदबिल्वः तस्य मायान्तरायास्य बाह्यालक्ष्मी महालक्ष्मी स्वाहा। वादेवसका गिरदेश मणिनाथः प्रातर्भूतोऽस्मिन् कीर्तिवृद्धिं ददातु मे। महालक्ष्मी स्वाहा। क्षुप्तिवासामलाब्देशां लक्ष्मीनाशयाम्यहं भूतिं समृद्धिं च सर्वानुग्रहे। महालक्ष्मी स्वाहा। गन्धद्वारां नित्यपोष्टां करी षडेन स्वयं सर्वभूतानां दानयोपहरे श्रियं। महालक्ष्मी स्वाहा। महालक्ष्मी स्वाहा। महालक्ष्मी स्वाहा। महालक्ष्मी स्वाहा। लक्ष्मीं जातवेदो मयावह। महालक्ष्मी स्वाहा। आद्राम्यकरणीं सुवर्णाभीं माले सदया निर्मयीं लक्ष्मीं जातवेदो मयावह। महालक्ष्मी स्वाहा। यावह जातवेदो लक्ष्मीमन्मगामिनीं यस्यां हिरण्यं भूतं गावो दास्योस्वान् पुरदानः। महालक्ष्मी स्वाहा। जसूलिव्रतो भूताजुह्यादाजमनमः सुक्तं पञ्चसहस्रं च श्रीकामसत्तं जपे। महालक्ष्मी स्वाहा। ॐ श्रीं ह्रीं ह्रीं कमले कमलालये प्रसीदा प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी महालक्ष्मी स्वाहा। ॐ श्रियै स्वाहा। वासुदेवा महिषिन्यै स्वाहा। प्रबोधन्यै अचिन्त्यानन्दविभावै स्वाहा। भावाभाविभाविन्यै स्वाहा। अहं भावात्मिकायै स्वाहा। पद्मायै स्वाहा। शान्तारचाकायै स्वाहा। ब्रह्म भागवतायै स्वाहा। सकलभित्यै स्वाहा। सर्वजगत्मन्यै स्वाहा। कार्योपूर्णायै स्वाहा। त्रयन्तरूपायै स्वाहा। आत्मनागामिन्यै स्वाहा। एकयोग्यायै स्वाहा। अशून्यभावकृत्यै स्वाहा। तेजः प्रभायिन्यै स्वाहा। व्याभावो भावै स्वाहा। आत्मभावे स्वाहा। कामदुहे स्वाहा। आत्मभूये स्वाहा। भावाभावै स्वाहा। दिव्यायै स्वाहा। भेद भेद का भागाय स्वाहा। सत्कुटुम्बे स्वाहा। आधारे स्वाहा। कामयोजाहे कर्यै स्वाहा। पंचशक्तमय्यै स्वाहा। आत्मवल्लभायै स्वाहा। भावाभानुगायै स्वाहा। सर्वमतायै स्वाहा। आत्मोहुण्यै स्वाहा। अपृत्कचारिण्यै स्वाहा। सौम्यायै स्वाहा। सौम्यरूपायै स्वाहा। अवविष्टायै स्वाहा। आद्यन्तरितायै स्वाहा। दिव्यै स्वाहा। भवभाव्य स्वरूपिण्यै स्वाहा। महाविभूत्यै स्वाहा। समतांगतायै स्वाहा। ज्योतिर्णेश्वर्यै स्वाहा। सर्वकारकर्यै स्वाहा। धर्म स्वभावै स्वाहा। आत्मगतः स्थिरायै स्वाहा। आज्ञा संयुक्तायै स्वाहा। स्वातरूपायै स्वाहा। देवर्स्थिरायै स्वाहा। तन्मर्दनीयै स्वाहा। सर्वभूतेश्वर्यै स्वाहा। सर्वभूतमात्रे स्वाहा। आत्मोहिन्यै स्वाहा। सर्वांग सुंदर्यै स्वाहा। सर्वपिन्यै स्वाहा। प्राप्ययोगिन्यै स्वाहा। विमुक्तन्यै स्वाहा। भक्तगम्यायै स्वाहा। संसार तारिण्यै स्वाहा। धर्मार्थवादिन्यै स्वाहा। योमनिलयायै स्वाहा। योम विग्रहायै स्वाहा। पंचयोमपत्यै स्वाहा। रक्षावृत्यै स्वाहा। प्राप्तपुरीण्यै स्वाहा। आनंदरूपायै स्वाहा। सर्वाप्तशालिन्यै स्वाहा। शक्तिनायिकायै स्वाहा। हिरण्यवर्णायै स्वाहा। हैरण्यपराकारायै स्वाहा। हेममालिन्यै स्वाहा। प्रस्फुरत्तायै स्वाहा। भद्रहोमायै स्वाहा। वेशिन्यै स्वाहा। रजतवस्त्रायै स्वाहा। स्वज्ञाकार्यमरायै स्वाहा। नित्युसुम्यै स्वाहा। व्योमचरण्यै स्वाहा। योगक्षेमवाहायै स्वाहा। सर्वशूलभायै स्वाहा। इच्छाक्रियात्मिकायै स्वाहा। महासुमहायै स्वाहा। निखिल प्रहारायै स्वाहा। वेदगोचरायै स्वाहा। विस्मयाधीन्यै स्वाहा। ब्रह्म संहितायै स्वाहा। सुगुणोत्तरायै स्वाहा। प्रज्ञापरमितायै स्वाहा। स्वाहा। सत्योपराजितायै स्वाहा। मनोज्ञायै स्वाहा। ज्ञानगम्यायै स्वाहा। नित्यमुक्तायै स्वाहा। आत्मसेन्यै स्वाहा। कृतशक्त्यै स्वाहा। सुगहानायै स्वाहा। भोगकृतशक्त्यै स्वाहा। गुणप्रियायै स्वाहा। स्वाहा। ज्ञानशक्त्यै स्वाहा। अनुपम्यायै स्वाहा। परशक्त्यै स्वाहा। निरामयायै स्वाहा। अंकलकायै स्वाहा। महाशक्त्यै स्वाहा। निराधारायै स्वाहा। विकासिन्यै स्वाहा। महामायायै स्वाहा। महानंदायै स्वाहा। ब्रह्मनित्यै स्वाहा। निराश्रायै स्वाहा। एक स्वरूपायै स्वाहा। त्रिविधायै स्वाहा। संख्यादितायै स्वाहा। निरंजनायै स्वाहा। आत्मशक्त्यै स्वाहा। नित्य शुचये स्वाहा। निर्विकल्पायै स्वाहा। सुदोषितायै स्वाहा। नित्य शांतायै स्वाहा। निस्तरंगायै स्वाहा। निर्मिणायै स्वाहा। सर्वभेदिन्यै स्वाहा। अंगिनायै स्वाहा। अविधेयात्मने स्वाहा। निषेध्यायै स्वाहा। सर्वपापवन्यै स्वाहा। निष्कामानायै स्वाहा। सर्ववर्षायै स्वाहा। अभेद्यायै स्वाहा। सर्वाधिन्यै स्वाहा। आनंदेश्यै स्वाहा। अपराधमितायै स्वाहा। निर्विका स्वाहा। तिरस्कारायै स्वाहा। अंगै स्वाहा। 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 अव्यक्तायै स्वाहा। सत्यै स्वाहा। अपरत्कर्यायै स्वाहा। अप्रतिहतायै स्वाहा। निहंत्रायै स्वाहा। यंत्रवाहिन्यै स्वाहा। आदरमूर्त्यै स्वाहा। महामूर्त्यै स्वाहा। अव्याक्तायै स्वाहा। विश्वगोपिन्यै स्वाहा। विश्वदोर्मानायै स्वाहा। अनवदगंयै स्वाहा। निर्वध्यायै स्वाहा। त्रिवर्गायतायै स्वाहा। अप्रमेदायै स्वाहा। अमृतदुःखायै स्वाहा। गूढ़हस्तायै स्वाहा। कुलंदिनायै स्वाहा। अविगितायै स्वाहा। तंत्र सिद्धायै स्वाहा। योग सिद्धायै स्वाहा। अमरेश्वर्यै स्वाहा। विश्वसुत्यै स्वाहा। तपन्यै स्वाहा। नित्य तृप्तायै स्वाहा। महोध्ये स्वाहा। शब्दात्यायै स्वाहा। शब्द सहायै स्वाहा। कृतज्ञायै स्वाहा। कृतलक्षणायै स्वाहा। त्रिवृत्तिन्यै स्वाहा। त्रिलोकस्थायै स्वाहा। भूर्वस्वर्योजन्यायै स्वाहा। अग्रहायै स्वाहा। अग्रहकार्यै स्वाहा। अनंताह्यायै स्वाहा। सर्वाधिसायिन्यै स्वाहा। योमपद्यायै स्वाहा। कृतधुरायै स्वाहा। पूर्णकामायै स्वाहा। महेश्वरायै स्वाहा। सुरवाच्यै स्वाहा। वाचकायै स्वाहा। सत्कथनायै स्वाहा। सर्वपाविन्यै स्वाहा। लक्ष्मणाय स्वाहा लक्षन्दे स्वाहा जगज्ज्येष्ठाय स्वाहा सुभवाहाय स्वाहा जगत्प्रतिष्ठाय स्वाहा गुणभद्रे स्वाहा गुणप्रभाविन्ये स्वाहा क्रियायोगात्मिकाय स्वाहा मूर्ताय स्वाहा पदस्थाय स्वाहा महाक्रमाय स्वाहा परम दिवे स्वाहा प्रथमजाय स्वाहा परमाप्ताय स्वाहा जगन्निधये स्वाहा आत्मानवाहिन्यै स्वाहा तुल्य स्वरूपाय स्वाहा समलक्षणाय स्वाहा तुल्य प्रत्याय स्वाहा समवसे स्वाहा मोदमानाय स्वाहा खड्गध्वजाय स्वाहा तुल्य चेष्टाय स्वाहा तुल्यशिलाय स्वाहा वरदाय स्वाहा कामरूपिण्यै स्वाहा समलगणच्छायै स्वाहा अनंतायै स्वाहा तुल्यभुत्यै स्वाहा सनातनायै स्वाहा सनातनाय स्वाहा मधर्यै स्वाहा सत्यसंकल्पायै स्वाहा भूमिजायै स्वाहा परमेश्वर्यै स्वाहा जगन्मात्रे स्वाहा सूत्रवत्यै स्वाहा धूतात्रै स्वाहा यशत्विन्यै स्वाहा महाबिलसायै स्वाहा सावित्रै स्वाहा प्रधानायै स्वाहा सर्वभाषिदिन्यै स्वाहा नानावपुषे स्वाहा बहुविधायै स्वाहा सर्वयज्ञायै स्वाहा पुण्यकृतनायै स्वाहा भूताश्रयायै स्वाहा ऋषिकेशाय स्वाहा अशोकाय स्वाहा स्वांगिविज्ञायै स्वाहा ब्रह्मत्विकाय स्वाहा पुण्यजन्यै स्वाहा सत्यकामाय स्वाहा समाधिभुवे स्वाहा हिरण्यगर्भाय स्वाहा गंभीराय स्वाहा गोधुल्यै स्वाहा कमलसाने स्वाहा जितक्रोधाय स्वाहा कुमुदिन्यै स्वाहा वैजन्त्यै स्वाहा मनोजवाय स्वाहा धनलक्ष्म्यै स्वाहा स्वस्तिकर्यै स्वाहा राजलक्ष्म्यै स्वाहा महासत्यै स्वाहा जयलक्ष्म्यै स्वाहा महागोष्ठ्यै स्वाहा मघोन्यै स्वाहा माधवप्रियायै स्वाहा पदगर्भायै स्वाहा वेदवत्यै स्वाहा विविक्तायै स्वाहा परमेष्ठिने स्वाहा सुवर्णवंदने स्वाहा महत्यै स्वाहा महायोगप्रियायै स्वाहा अनघायै स्वाहा पदोस्थितायै स्वाहा वेदमम्यै स्वाहा कुमुदायै स्वाहा जयवाहिन्यै स्वाहा संहृत्यै स्वाहा निर्मितायै स्वाहा ज्योतिषे स्वाहा नियत्यै स्वाहा देवधात्वाय स्वाहा रुद्रबंधाय स्वाहा सिंधमत्यै स्वाहा वेदमात्रे स्वाहा मधुव्रताय स्वाहा विश्वंभराय स्वाहा हेमवत्यै स्वाहा समुद्राय स्वाहा इच्छाविहारिण्यै स्वाहा अनुकूलाय स्वाहा यज्ञवत्यै स्वाहा सत्कोट्यै स्वाहा सुपेशलाय स्वाहा धर्मोदयाय स्वाहा धर्मसेवाय स्वाहा सुकरमाय स्वाहा सभावत्यै स्वाहा भीमाय स्वाहा ब्रह्मसुताय स्वाहा मध्यप्रभाय स्वाहा देवर्षविधिन्याय स्वाहा देवभोग्याय स्वाहा महाभाग्याय स्वाहा प्रतिज्ञाय स्वाहा पूर्णसेवध्यै स्वाहा स्वर्णाय स्वाहा विजयप्रख्याय स्वाहा भोगिन्यै स्वाहा भोगदायिन्यै स्वाहा। वसुप्रणायै स्वाहा उत्तममध्ये स्वाहा गायत्र्यै स्वाहा कमलोद्भवायै स्वाहा विद्युत्प्रियायै स्वाहा पद्मचिह्न्यै स्वाहा वरिष्ठायै स्वाहा कमलेच्छणायै स्वाहा पद्मप्रियायै स्वाहा सुप्रसन्नायै स्वाहा प्रमोदाय स्वाहा प्रियपराक्रमाय स्वाहा विश्वभूषाय स्वाहा कांतिमत्यै स्वाहा कृष्णाय स्वाहा पीडावरो सुक्त्यै स्वाहा रोचिस्क्रयै स्वाहा स्वप्रकाशाय स्वाहा शोभमानाय स्वाहा विहंगमाय स्वाहा देवांगस्थाय स्वाहा प्रणित्याय स्वाहा कामवत्साय स्वाहा महामत्यै स्वाहा इल्वल्लाय स्वाहा उत्पल्लन्नभाय स्वाहा अधिसमन्यै स्वाहा वर्णिन्यै स्वाहा स्वनिष्ठाय स्वाहा पद्मनीलाय स्वाहा सद्गत्यै स्वाहा पदगन्धिन्याय स्वाहा पद्मवर्णाय स्वाहा कामयोन्यै स्वाहा चंडिकाय स्वाहा चारुगोपनाय स्वाहा श्रुतिसुनुस्ताय स्वाहा पद्मधराय स्वाहा पूज्याय स्वाहा त्रैलोक्यमोहिन्यै स्वाहा नित्यकन्याय स्वाहा विदुमालिन्यै स्वाहा उच्चाय स्वाहा सर्वगन्धिन्याय स्वाहा गंधात्मिकाय स्वाहा सुरसिकाय स्वाहा दीप्तमूर्त्यै स्वाहा सुपद्मायै स्वाहा वृषोषणीयै स्वाहा सौम्यमुख्यै स्वाहा सुभगायै स्वाहा विष्टरसुक्त्यै स्वाहा स्मितानाय स्वाहा चारुगत्यै स्वाहा निम्नाभ्यै स्वाहा महासतन्यै स्वाहा निधरण्यै स्वाहा भगवत्यै स्वाहा सुकांतायै स्वाहा वामलोचनायै स्वाहा पल्लवांगै स्वाहा पद्मनसे स्वाहा पद्मोधाय स्वाहा महापद्मर्षे स्वाहा सरस्वत्यै स्वाहा चारुहासाय स्वाहा शुभदृष्ट्यै स्वाहा कुकुधिन्यै स्वाहा कम्बुग्रीवाय स्वाहा सुजगनाय स्वाहा रक्तबाण्यै स्वाहा मनोरमाय स्वाहा पदिन्यै स्वाहा मंदगामिन्यै स्वाहा चतुष्टाय स्वाहा चतुर्भुजाय स्वाहा सुबरेखाय स्वाहा विलासध्रुवे स्वाहा सुकवारणीयै स्वाहा कलावत्यै स्वाहा ऋजुनासाय स्वाहा कलरवाय स्वाहा वरारोहाय स्वाहा तलोदर्यै स्वाहा संध्याय स्वाहा विमधराय स्वाहा पूर्वभाषिणे स्वाहा श्रीहमाय स्वाहा इक्षुजापाय स्वाहा सोमसराय स्वाहा दिव्यभूषाय स्वाहा मनोहराय स्वाहा वासव्यै स्वाहा पाण्डच्छराय स्वाहा कर्भोरवे स्वाहा तिलोत्तमाय स्वाहा शिवन्तिन्यै स्वाहा प्राणशक्त्यै स्वाहा विश्वणीयै स्वाहा असुधारिण्यै स्वाहा भद्रायै स्वाहा जयावदाय स्वाहा चंद्रवदान्यै स्वाहा कुटलालकाय स्वाहा चिद्रंबराय स्वाहा चित्रगंधाय स्वाहा रत्नमौलि सुज्वाल्यै स्वाहा दिव्यायुधाय स्वाहा दिव्यमालाय स्वाहा विस्खाय स्वाहा चित्रवाहनाय स्वाहा अंबिकाय स्वाहा सिंधुतनाय स्वाहा निःसरण्यै स्वाहा सुमहासिन्यै स्वाहा साम्प्रियाय स्वाहा नवमृग्यै स्वाहा सर्वशिव्याय स्वाहा वरांगनाय स्वाहा गंधदाराय स्वाहा। दूराधर्षाय स्वाहा। नित्यपुष्टाय स्वाहा। करश्रेणीय स्वाहा। देवजुष्टाय स्वाहा। दिव्यवर्णाय स्वाहा। दिव्यगंधाय स्वाहा। स्वकधर्माय स्वाहा। अनंतरूपाय स्वाहा। अनंतस्थाय स्वाहा। सर्वदानमंगाय स्वाहा। यज्ञसन्याय स्वाहा। महावृष्टय स्वाहा। सर्वपूज्याय स्वाहा। वटक्रियाय स्वाहा। योगप्रियाय स्वाहा। व्यन्नभाय स्वाहा। अनंताश्रिय स्वाहा। अतीन्द्रियाय स्वाहा। योतगिस्ते स्वाहा। सत्यरजाय स्वाहा। योगमाय स्वाहा। पुरातन्य स्वाहा। सर्वेश्वर्य स्वाहा। सुतरुण्यै स्वाहा। शरण्याय स्वाहा। धर्मवेदाय स्वाहा। सुतराय स्वाहा। सवित स्वाहा। योगिन्यै स्वाहा। योग सिद्ध्याय स्वाहा। सृष्टशक्त्यै स्वाहा। देवमान भूते स्वाहा। मंगलवेताय स्वाहा। संहार शक्त्यै स्वाहा। प्रबलाय स्वाहा। निपराधाय स्वाहा। परावराय स्वाहा। उत्तरारण्यै स्वाहा। तार्यन्ते स्वाहा। शाश्वत्यै स्वाहा। शिविन्द्रियाय स्वाहा। महाश्रियै स्वाहा। अजहत्कृत्यै स्वाहा। योगश्रियै स्वाहा। सिद्धिसाधन्यै स्वाहा। पुण्यश्रियै स्वाहा। पुण्यनिलयाय स्वाहा। ब्रह्मश्रियै स्वाहा। ब्रह्मांड प्रियाय स्वाहा। राजप्रियाय स्वाहा। राजकलिताय स्वाहा। फलश्रियै स्वाहा। स्वर्गदायिन्यै स्वाहा। देवश्रियै स्वाहा। अदेवकतायै स्वाहा। वेदश्रियै स्वाहा। श्रुतिभागिण्यै स्वाहा। तमोपहाय स्वाहा। अभ्यनिधेय स्वाहा। लक्ष्मणाय स्वाहा। हृदयंगमाय स्वाहा। मृतज्विन्यै स्वाहा। शुभ्राय स्वाहा। चंद्रगाय स्वाहा। सर्वोत्मुख्यै स्वाहा। सर्वोत्माय स्वाहा। मंत्रविंद्याय स्वाहा। मैथिल्यै स्वाहा। प्रियदर्शनाय स्वाहा। सत्यभामाय स्वाहा। वेद विद्याय स्वाहा। सीताय स्वाहा। प्रणतपोड़िसे स्वाहा। मूल प्रकृत्यै स्वाहा। ईशानाय स्वाहा। शिवदाय स्वाहा। दीप प्रदीपिन्यै स्वाहा। अभिप्रियाय स्वाहा। सैर्वृत्यै स्वाहा। रुक्मिण्यै स्वाहा। सर्वाचर्यै स्वाहा। गंधारिण्यै स्वाहा। परगत्यै स्वाहा। तव गर्भाय स्वाहा। भवा भवाय स्वाहा। अंधवर्यै स्वाहा। महामुद्राय स्वाहा। विश्वदुर्गाय स्वाहा। महाबलाय स्वाहा। मंदन्यै स्वाहा। लोकधारिण्यै स्वाहा। अदृश्याय स्वाहा। स्वर्गृत्यै स्वाहा। देवसेनाय स्वाहा। आत्मफलदाय स्वाहा। वसुधाय स्वाहा। मुख्यवार्ताय स्वाहा। क्षीराधराय स्वाहा। हृदम्यै स्वाहा। जुहत्यै स्वाहा। यज्ञदक्षिणाय स्वाहा। योगनिद्राय स्वाहा। योगरताय स्वाहा। ब्रह्मचराय स्वाहा। दुरत्याय स्वाहा। सिग्भिक्षाय स्वाहा। महादुर्गाय स्वाहा। जयंताय स्वाहा। खड्गवाहिन्यै स्वाहा। जगत्प्रियाय स्वाहा। विरूपाक्षे स्वाहा। स्वर्णाय स्वाहा। कृतपिण्यै स्वाहा। कात्यायन्यै स्वाहा। कालत्रयाय स्वाहा। निवृदिष्टाय स्वाहा। करालिकाय स्वाहा। त्रिशूलिन्यै स्वाहा। खड्गधराय स्वाहा। महाकालाय स्वाहा। इंद्रमालिन्यै स्वाहा। एकवीराय स्वाहा। भद्रकाले स्वाहा। सौरध्यै स्वाहा। कुलसद्धाय स्वाहा। नारायण्यै स्वाहा। जगत्पूर्ण्यै स्वाहा। उवर्राय स्वाहा। दृढ़प्रसवे स्वाहा। यज्ञकामाय स्वाहा। लीलियानाय स्वाहा। तीर्थकरी स्वाहा उग्रविक्रमाय स्वाहा गुरमुदाय स्वाहा अत्यागुराय स्वाहा वाराहि स्वाहा मातृभाषिणी स्वाहा असक्रांताय स्वाहा सत्कांताय स्वाहा विष्णुकांताय स्वाहा ऋजुरायणी स्वाहा वैरचिन्यै स्वाहा नासिंहाय स्वाहा जिमुताय स्वाहा जुम्भदेक्षणाय स्वाहा दिशाविधाय स्वाहा विश्वशक्त्यै स्वाहा निजशक्त्यै स्वाहा सुदर्शन्यै स्वाहा प्रतित्यै स्वाहा जगत्यै स्वाहा वधारिण्यै स्वाहा कालिन्यै स्वाहा अयोध्याय स्वाहा अचिन संतन्याय स्वाहा महारत्नाय स्वाहा सुखावाहै स्वाहा राजवत्यै स्वाहा अगपद्विहाय स्वाहा विनयत्यै स्वाहा महासनाय स्वाहा अमृतसदिन्यै स्वाहा सीमायै स्वाहा यज्ञगर्भाय स्वाहा समीक्षणाय स्वाहा आकुत्यै स्वाहा ऋगुज सामवेधोसाय स्वाहा आरामधुष्कराय स्वाहा सोमपाय स्वाहा माधव्यै स्वाहा नित्कालयाय स्वाहा करुणार्चिताय स्वाहा योगोण्याय स्वाहा स्थाजुष्ठाय स्वाहा वैवर्णाय स्वाहा जितासुराय स्वाहा यज्ञविद्याय स्वाहा गुह्यविद्याय स्वाहा अध्यात्मविद्याय स्वाहा कृतांगमाय स्वाहा आपवन्यै स्वाहा कालातीताय स्वाहा समुद्रियाय स्वाहा हरभक्ताय स्वाहा हरिशमणाय स्वाहा महामाय स्वाहा कुलकामाय स्वाहा अमरावत्यै स्वाहा सूर्याय स्वाहा दुष्प्रहाराय स्वाहा देवक्यै स्वाहा वसुदेवताय स्वाहा सौदामिन्यै स्वाहा मेघरथाय स्वाहा सिद्धियाय स्वाहा दैत्मर्दिन्यै स्वाहा श्रेयस्कर्यै स्वाहा चित्रीलाय स्वाहा एकाहिन्यै स्वाहा रत्नपादुकाय स्वाहा मनस्मानाय स्वाहा तुलस्यै स्वाहा रोगनाशिन्यै स्वाहा पुरप्रथाय स्वाहा तेजविश्वानाय स्वाहा सुखोज्ज्वलाय स्वाहा मंदरेखाय स्वाहा अमृतसन्यै स्वाहा ब्रह्मिष्ठाय स्वाहा वैस्मन्यै स्वाहा जुगमाणियै स्वाहा गुरुत्माय स्वाहा कादम्बर्यै स्वाहा ब्रह्मरताय स्वाहा विद्यात्रे स्वाहा उज्ज्वलहितकाय स्वाहा उच्छोभ्याय स्वाहा सरतोभद्राय स्वाहा पुयस्वाय स्वाहा स्वस्ति दक्षिणाय स्वाहा सहस्रास्याय स्वाहा ज्ञानमात्रे स्वाहा स्वान्यै स्वाहा असेवन्द्यै स्वाहा प्रत्यग्वराय स्वाहा वारणवत्यै स्वाहा अनुसराय स्वाहा दारासदाय स्वाहा अरुंधत्यै स्वाहा कुंडलिन्यै स्वाहा भव्याय स्वाहा दुर्गतिनाशिन्यै स्वाहा मृत्युंजयाय स्वाहा त्रासहाराय स्वाहा निम्भ्याय स्वाहा शत्रुसुदुन्यै स्वाहा एकक्षराय स्वाहा सुभदर्यै स्वाहा सूर्पाक्षाय स्वाहा व्रतादुलाय स्वाहा जगदिवसाय स्वाहा पदुमन्यै स्वाहा हरिभद्राय स्वाहा धुंधराय स्वाहा बलप्रियाय स्वाहा अवन्यै स्वाहा चक्रहृदयाय स्वाहा कामुदीर्घाय स्वाहा सर्वमंदात्मकाय स्वाहा विद्युति स्वाहा यशोदाय स्वाहा सर्वजन्यै स्वाहा भजत्राश्रयाय स्वाहा भूम्यै स्वाहा वैषभ्यै स्वाहा सुदोर्जलाय स्वाहा सुसेनाय स्वाहा लोक विद्यान्याय स्वाहा कामसुवे स्वाहा जगदाधिभुवे स्वाहा वेदान्योच्चे स्वाहा जिज्ञासाय स्वाहा मनीषाय स्वाहा समदर्शन्यै स्वाहा सहस्रशक्त्यै स्वाहा आवृत्यै स्वाहा सुस्त्राय स्वाहा श्रेयासन्यै स्वाहा। रोहिण्यै स्वाहा। स्वाहा। रेवत्यै स्वाहा। स्वाहा। चंद्रोसर्यै स्वाहा। स्वाहा। भद्रमोदिन्यै स्वाहा। स्वाहा। हर्यायै स्वाहा। स्वाहा। गभप्रियायै स्वाहा। स्वाहा। विषभाविन्यै स्वाहा। स्वाहा। सुभिभाविन्यै स्वाहा। स्वाहा। सुपदृश्यायै स्वाहा। स्वाहा। कामजनन्यै स्वाहा। स्वाहा। अप्रमत्तायै स्वाहा। स्वाहा। दलिन्दिकायै स्वाहा। जगोदन्यै स्वाहा। मोक्षमल्म्यै स्वाहा। सुदर्लभाय स्वाहा। भास्कर्यै स्वाहा। पुण्यगृहस्थाय स्वाहा। स्वाहा। मनोज्ञाय स्वाहा। विप्रदाय स्वाहा। लोकास्मन्यै स्वाहा। अच्युतार्थाय स्वाहा। पुष्कलाय स्वाहा। जगदाकृत्यै स्वाहा। विचितहारिण्यै स्वाहा। कान्दायै स्वाहा। भाविन्यै स्वाहा। भूतभाविन्यै स्वाहा। प्राणिन्यै स्वाहा। प्राणदायै स्वाहा। विद्वते स्वाहा। विश्वब्रह्माण्डवसिन्यै स्वाहा। संपूर्णायै स्वाहा। परमोत्साहाय स्वाहा। श्रीपत्यै स्वाहा। श्रीमत्यै स्वाहा। श्रुत्यै स्वाहा। श्रेयन्त्यै स्वाहा। श्रेयमाणाय स्वाहा। क्षम्याय स्वाहा। विश्वरूपाय स्वाहा। प्रसादिन्यै स्वाहा। हर्षिण्यै स्वाहा। प्रथमाय स्वाहा। सर्वाय स्वाहा। विशालाय स्वाहा। कामहर्षिण्यै स्वाहा। सुप्रतिज्ञाय स्वाहा। प्रश्निमत्यै स्वाहा। निर्वृत्यै स्वाहा। योधाधिपाय स्वाहा। पराय स्वाहा। सुयज्ञाय स्वाहा। मधुराय स्वाहा। श्रीदाय स्वाहा। देवरात्यै स्वाहा। महामनसे स्वाहा। स्थूलाय स्वाहा। सर्वाकृत्यै स्वाहा। सूक्ष्माय स्वाहा। निम्नवाग्यै स्वाहा। तमोदाय स्वाहा। तुष्ट्यै स्वाहा। वार्गस्त्रियै स्वाहा। पुष्ट्यै स्वाहा। सर्वायै स्वाहा। नद्यायै स्वाहा। स्वरसौर्ण्यै स्वाहा। सत्मात्मकायै स्वाहा। शब्दशक्त्यै स्वाहा। वसिष्ठाय स्वाहा। वायुमूर्त्यै स्वाहा। अमायै स्वाहा। अनुच्छिक्यै स्वाहा। त्रिवर्तायै स्वाहा। दण्डनित्यै स्वाहा। नियमाज्ञाय स्वाहा। व्याले स्वाहा। आकर्षणीय स्वाहा। द्योत्याय स्वाहा। महादेव्यै स्वाहा। अपराजिताय स्वाहा। कपिलाय स्वाहा। पिंगलाय स्वाहा। स्वस्थाय स्वाहा। बलाक्यै स्वाहा। गोनदिन्यै स्वाहा। अजिताय स्वाहा। अर्षणीय स्वाहा। छान्द्यै स्वाहा। गरुडाय स्वाहा। गरुडासनाय स्वाहा। हितादन्यै स्वाहा। अनुग्रहाय स्वाहा। नित्याय स्वाहा। ब्रह्मविद्याय स्वाहा। हिरण्यम्यै स्वाहा। मह्यै स्वाहा। सुदविद्याय स्वाहा। पृथिव्यै स्वाहा। सदानन्दाय स्वाहा। असुमालिन्यै स्वाहा। यज्ञाश्रयाय स्वाहा। ख्यातिपिराय स्वाहा। सत्तव्याय स्वाहा। धृष्टै स्वाहा। त्रिकलगाय स्वाहा। सबोधन्यै स्वाहा। सतपूर्णाय स्वाहा। विजयाय स्वाहा। वसुमत्यै स्वाहा। कलाय स्वाहा। शिवाय स्वाहा। सुप्रियाय स्वाहा। ख्यात्यै स्वाहा। जीवतन्यै स्वाहा। पुनर्वसे स्वाहा। शिवाचे स्वाहा। भक्तात्यार्यै स्वाहा। रक्षाय स्वाहा। परीक्षाय स्वाहा। यज्ञ संभवाय स्वाहा। भद्राय स्वाहा। पुष्करणीय स्वाहा। पूर्णाय स्वाहा। गणयाय स्वाहा। दरिद्रभोजन्याय स्वाहा। अन्याय स्वाहा। मन्याय स्वाहा। पद्मनेम्यै स्वाहा। भार्गव्यै स्वाहा। बसवदन्याय स्वाहा। त्रिप्रवृत्त्यै स्वाहा। सत्कृत्यै स्वाहा। नित्सिभ्याय स्वाहा। अजघानसन्याय स्वाहा। सज्ञाय स्वाहा। निशक्त्याय स्वाहा। पुरुषाय स्वाहा। पूर्वाय स्वाहा। वनमालाय स्वाहा। वसुधनाय स्वाहा। पृथिव्यै स्वाहा। मतोत्काय स्वाहा। महाहल्याय स्वाहा। मंडलाय स्वाहा। असितमादनाय स्वाहा। सर्वेश्वर्य स्वाहा। नित्योदयाय स्वाहा। उदार्य स्वाहा। ब्रह्माणाय स्वाहा। मधुधाय स्वाहा। चंद्रकादुताय स्वाहा। सूर्याय स्वाहा चतुस्राय स्वाहा मनोजराय स्वाहा बालवै स्वाहा कुमार्यै स्वाहा विभत्यै स्वाहा करुणाय स्वाहा भक्तवत्सल्याय स्वाहा मेदिन्यै स्वाहा उपनिषमिश्राय स्वाहा सुमयोरये स्वाहा धनेश्वर्यै स्वाहा धर्मशरणे स्वाहा सुचरिताय स्वाहा बोधाय स्वाहा शोभाय स्वाहा सुवल्चनाय स्वाहा यमुनाय स्वाहा अचोरणीय स्वाहा गंगाय स्वाहा मंदाकिन्यै स्वाहा अमलाशयाय स्वाहा गोदाय स्वाहा गोदावरी स्वाहा चंद्रभागाय स्वाहा कोबर्यै स्वाहा उदवंते स्वाहा श्रीलावल्यै स्वाहा कुह्यै स्वाहा राकाय स्वाहा वाराण्यै स्वाहा सिंधमुत्यै स्वाहा अमाय स्वाहा पुतर्ये स्वाहा महात्मिकाय स्वाहा स्फुतरे स्वाहा व्याख्याय स्वाहा सूत्राय स्वाहा प्रजावत्यै स्वाहा वृद्ध्यै स्वाहा स्थे स्वाहा ध्रुवाय स्वाहा दुर्धे स्वाहा त्रिगुणाकार्यै स्वाहा गुणाग्रहाय स्वाहा अमोघाय स्वाहा शांतिदाय स्वाहा सत्याय स्वाहा ज्ञानदाय स्वाहा उत्कर्षणीय स्वाहा शिवाय स्वाहा प्रकृत्यै स्वाहा भामिन्यै स्वाहा लोलान्यै स्वाहा कमलाय स्वाहा कमभिः स्वाहा उदर्यै स्वाहा प्रज्ञाय स्वाहा रामाय स्वाहा हराय स्वाहा संधर्व्याय स्वाहा सुभद्राय स्वाहा सर्वमंगलाय स्वाहा नंदाय स्वाहा भद्राय स्वाहा जयाय स्वाहा रिक्ताय स्वाहा चितपूर्णाय स्वाहा ऋतंभराय स्वाहा काष्ठाय स्वाहा कोमश्रियै स्वाहा निष्ठायै स्वाहा काम्यायै स्वाहा राम्यायै स्वाहा धरायै स्वाहा स्मृत्यै स्वाहा संखिन्यै स्वाहा चक्रिण्यै स्वाहा श्यामाय स्वाहा सामाय स्वाहा पुत्राय स्वाहा रमाय स्वाहा भुत्यै स्वाहा शांतिदाय स्वाहा शुद्ध्यै स्वाहा सिद्ध्यै स्वाहा गिरिजाय स्वाहा ज्वल्भाय स्वाहा अव्याय स्वाहा वारण्यै स्वाहा गौर्यै स्वाहा इंद्रायै स्वाहा लक्ष्म्यै स्वाहा मेधायै स्वाहा श्रद्धायै स्वाहा अप्रभायै स्वाहा द्युतये स्वाहा सुधाय स्वाहा स्वाहाय स्वाहा रक्तिरुषाय स्वाहा बसवे स्वाहा विद्याय स्वाहा धृते स्वाहा सभाय स्वाहा शिष्टाय स्वाहा इष्टाय स्वाहा शुच्यै स्वाहा भ्रात्यै स्वाहा सुधार्यै स्वाहा अशौर्याय स्वाहा अमृताय स्वाहा रमणीयै स्वाहा एकार्यै स्वाहा सरदाम्बाय स्वाहा समेधाय स्वाहा रत्याय स्वाहा सुभाचराय स्वाहा रत्नवल्यै स्वाहा भारत्यै स्वाहा क्रीडाय स्वाहा धीराय स्वाहा धियै स्वाहा केवलाय स्वाहा आत्मदाय स्वाहा यस्यै स्वाहा तस्यै स्वाहा सुवध्यै स्वाहा समित्याय स्वाहा तस्यै स्वाहा नीलाय स्वाहा राधाय स्वाहा अमृतभुवाय स्वाहा विभुत्ताय स्वाहा निष्कालाय स्वाहा रम्याय स्वाहा रक्षाय स्वाहा सर्वविमलाय स्वाहा क्षमाय स्वाहा प्राप्ते स्वाहा वासनिखिलाय स्वाहा भूर्विजाय स्वाहा महागंगादाय स्वाहा वरधुर्याय स्वाहा सुधाय स्वाहा ह्रिय स्वाहा भुवे स्वाहा कामिन्ये स्वाहा शोकासन्यै स्वाहा म्यायै स्वाहा प्रीत्यै स्वाहा सहनाय स्वाहा नर्मदाय स्वाहा गोकुलश्राय स्वाहा अकप्रभाय स्वाहा रसेभाय स्वाहा श्रीनीलाय स्वाहा इंद्रप्रभाय स्वाहा अद्यभूताय स्वाहा श्रियै स्वाहा कृशान प्रभाय स्वाहा। वज्रलंबनाय स्वाहा। सर्वभूतमिदिन्याय स्वाहा। भोगप्रियाय स्वाहा। भोगवत्यै स्वाहा। भोगिन्द्र स्नानाय स्वाहा। अश्वपुर्याय स्वाहा। रथमध्याय स्वाहा। हस्तिरथ प्रबोधिन्यै स्वाहा। सर्वलक्षणक्षिणाय स्वाहा। सर्वलोकभृङ्ग्याय स्वाहा। सर्वमंगलमांगल्याय स्वाहा। ओम दृष्टादृष्ट फलप्रदाय स्वाहा। ओम श्रीं ह्रीं श्रीं कमले कमलालय प्रसीदा प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी स्वाहा। हिरण्यवर्णां हरणीं सुवर्णरस्रजां चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मयावह महालक्ष्मी स्वाहा। तामयावह जातवेदो लक्ष्मी हिरण्यं विन्देयं कामसं मृगाणां महालक्ष्मी स्वाहा। अश्वपुरवारथमध्यादिनाद प्रबोधिनीं श्रियं देवीं भवे श्रीमादेवी सुता महालक्ष्मी स्वाहा। कांसोद्विराहिरण्यप्राकारामाद्रां ज्वलन्तीं तृप्तातर्पयन्तीं पद्मवेदितां पद्मवर्णां तामिहो भवै श्रियं महालक्ष्मी स्वाहा। चन्द्राभ्रासां यस्सा ज्वलन्तीं श्रियं लोके देव जुष्टामुदारां पन्तां पदनीं शरणं प्रपदे लक्ष्मीनस्तां तां महालक्ष्मी स्वाहा। वर्णे तपसोऽधियातो वनस्पति स्तोऽपि ज्योतिर्विल्वहतस्य फलानि तपसानन्दो मायान्त्राय स्वाह्यां लक्ष्मी महालक्ष्मी स्वाहा। देवस्काकृतेषामणिनाथः प्रादुर्भूतो राष्ट्रेऽस्मिन् कृतमध्यं ददातु मे महालक्ष्मी स्वाहा। ज्येष्ठां लक्ष्मीनास्याम्यहं भूतिं समृद्धिं च सर्वानुर्तमे गृहात् महालक्ष्मी स्वाहा। द्वारां दुराधर्षां पुष्टां करे शरणिं स्वरिं सर्वभूतानां दाम्योपाभय श्रियां महालक्ष्मी स्वाहा। मनसा कामो आकुतिं वाचा सत्यमधीमहि पशूनां रूपमन्द्रस्य मैत्रीस्य तामसा महालक्ष्मी स्वाहा। कर्तमेना प्रजाभूतामयि सम्भव कर्तमासे मासे मे कुले मातरं पद्मालिनीं महालक्ष्मी स्वाहा। गृहाणि जगलितावस्मे गृहे निज देवी मातरं श्रियमासे मे कुले महालक्ष्मी स्वाहा। पिङ्गलां पद्मालिनीं चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मयावह महालक्ष्मी स्वाहा। कर्णिं स्वर्णां हें मालिनीं श्रियां मृण्मयीं लक्ष्मीं जातवेदो मयावह महालक्ष्मी स्वाहा। मयावह जातवेदो लक्ष्मीमनुगामिनीं यस्यां मृणं प्रभूतं गाहुदास्वामिन्देहं मृजानः महालक्ष्मी स्वाहा। व्रतो भुतुमासु ह्याजाजमनुहं सुक्तं पञ्चषष्टं स श्रीकामसत्तं च महालक्ष्मी स्वाहा। हिरण्यवर्णां हरिणीं श्रीं ह्रीं श्रीं कमले कमलालय प्रीता प्रीता श्रीं ह्रीं श्रीं महालक्ष्मी स्वाहा। ॐ हिरण्यवर्णां हरिणीं सुरष्टां चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मयावह महालक्ष्मी स्वाहा। मयावह जातवेदो लक्ष्मीमनुगामिनीं यस्यां मृणं विन्देयं कामस्वमृजानः महालक्ष्मी स्वाहा। प्रथमत्यामसिनाथ प्रमोदनीयं श्रियां देवीं भवे श्रियमादेवी जस्पदां महालक्ष्मी स्वाहा। जस्पदां हृदयप्राकारामाद्रां ज्वलन्तीं तृप्तां दर्पयन्तीं पद्मेस्तां पद्मवर्णां दाम्यो भवे श्रियां महालक्ष्मी स्वाहा। चन्द्रां प्रवासाय यस्सा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रबुद्धे लक्ष्मीनस्तां तां पिणे महालक्ष्मी स्वाहा। आदित्यवर्णे तपसोऽधियातो वनस्पतिस्थो विज्योतिर्बिल्वातस्य फलानि तपसानन्दो मायान्त्राय स्वाया लक्ष्मी महालक्ष्मी स्वाहा। मां देवस्काकृति श्यामणिनाथः प्रादुर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कृतमध्यं ददातु मे महालक्ष्मी स्वाहा। चन्द्रवासामलाञ्ज्येष्ठां लक्ष्मीनास्यां मम भूतिं समृद्धिं च सर्वानुर्तमे गृहात् महालक्ष्मी स्वाहा। द्वारां द्वादशानुपुष्टां करे शरणिं स्वरिं सर्वभूतानां दाम्योपाभय श्रियां महालक्ष्मी स्वाहा। कामो आकुतिं वाचा सतमधीमहि पशूनां रूपमन्तस्य मैत्रीस्य तामसः महालक्ष्मी स्वाहा। प्रजाभूतामयि सम्भवकृतमास्यं वासे मे कुले मातरं पद्मालिनीं महालक्ष्मी स्वाहा। आपास्यं जगधाने जगलितावस्मे गृहे निज देवी मातरं श्रियं वासे मे कुले महालक्ष्मी स्वाहा। मातरां पुष्करणीं पुष्टिं पिङ्गलां पद्मालिनीं चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मे आवह महालक्ष्मी स्वाहा। आसां व्याकरणीं यशीं सुवर्णां हें मालिनीं सूर्यां मृण्मयीं लक्ष्मीं जातवेदो मे आवह महालक्ष्मी स्वाहा। तामयावह जातवेदो लक्ष्मीं ब्रह्मगामिनीं यस्यां हिरण्यं प्रभूतं गाहुदासोऽस्मान् विन्देहं मृजानः महालक्ष्मी स्वाहा। या सुचिप्रतोभुतुमाजु ह्याजाजमनमहं सत्तं पञ्चसत्यं च श्रीकामः सत्तं जपे महालक्ष्मी स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीदा प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी स्वाहा। हिरण्यवर्णां हरिणीं सुवर्णस्तां चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मयावह महालक्ष्मी स्वाहा। कामयावह जातवेदो लक्ष्मीं मृगामिनीं यस्यां हिरण्यं विन्देयं कामसमृजानः महालक्ष्मी स्वाहा। पूर्वानुसमध्यामसिनाथ प्रमोदिनीं श्रियं देवीं भवे श्रीमादेवी जस्पदां महालक्ष्मी स्वाहा। तां हृदयप्राकारामात्रां ज्वलन्तीं दत्तां दर्पयन्तीं पद्मेस्तां पद्मवर्णां दाम्योपभय श्रियां महालक्ष्मी स्वाहा। चन्द्रारवासां यस्सा ज्वलन्तीं श्रियं लोके देवजुष्टां रारां तां पद्मिनीं शरणं प्रपदे लक्ष्मीनस्तां तां विणे महालक्ष्मी स्वाहा। आदित्यवर्णे तपसो। तपसोद्यातो वनस्पतिस्थो विचोत बिल्वा तस्य फलानि तपसादन्तो मायान्द्रायास्माया लक्ष्मी महालक्ष्मी स्वाहा। उभयद्वां देवसुखाकृत्यस्यामणिना सह प्रातुर्भूतो राष्ट्रेऽस्मिन् कृतमध्यं ददातु मे। महालक्ष्मी स्वाहा। चतुरासां लाञ्जष्टां लक्ष्मीनास्यां हेमभूतिं समृद्धिं च सर्वानिर्तु मे गृहात्। महालक्ष्मी स्वाहा। द्वारां द्वादशां पुष्टां करिष्णीं सर्वीं सर्वभूतानां दामयोपापै श्रियां। महालक्ष्मी स्वाहा। गामो आगुतिं वाचसत्यमसीमहि भगो नाम रूप मन्द्रस्य मैस्त्रीस तामस। महालक्ष्मी स्वाहा। सर्वेण प्रजाभूतामय सम्भव कर्तमस्त्रियमोऽसय मे कुले मातरं पद्मालिनीं। महालक्ष्मी स्वाहा। अपद्रं दग्धानि च क्लीतवस्मे गृहिणी देवी मातरं श्रियमोऽसय मे कुले। महालक्ष्मी स्वाहा। आरामुस्करणिमुष्टिं पिङ्गलां पद्मालिनीं चन्द्रां मृण्मयी लक्ष्मीं जातवेदो मया वः। महालक्ष्मी स्वाहा। आद्रामयकरणिमेष्टिं सुवर्णां मालिनीं सूर्यां मृण्मयी लक्ष्मीं जातवेदो मया वः। महालक्ष्मी स्वाहा। कामयाव जातवेदो लक्ष्मीं मृगां प्रभूतं गाहुदास्वस्मान् विन्देह मृजानः। महालक्ष्मी स्वाहा। या सुजीव्रतोभवतु पाजुष्याजाजमनभां सुक्तं पंचसं च श्रीकामः सत्तं जपे। महालक्ष्मी स्वाहा। ओम श्रीं ह्रीं श्रीं कमले कमलालय प्रसीदा प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी स्वाहा। सोम श्री हिरण्यवर्णां हरिणीं सुवरस्तां चन्द्रां मृण्मयी लक्ष्मीं जातवेदो मया वः। महालक्ष्मी स्वाहा। कामयाव जातवेदो लक्ष्मीं मृगामिनीं यस्यां मरणं विन्देयं कामस्वमृजानः। महालक्ष्मी स्वाहा। असुब्रुवां रथमत्यां हस्तिनाथ प्रबोधिनीं श्रियां देवीं वहवै श्रीमादेवी जुष्पतां। महालक्ष्मी स्वाहा। स्मितां हृदयप्रागावां मात्रां द्वारं दत्तां दर्पयन्ति पद्मेस्तां पद्मूणां नामयोपापै श्रियां। महालक्ष्मी स्वाहा। चन्द्रां यस्याजन्तिं श्रियं लोके देव जुष्टां दानां तां पद्मिनीं शरणं प्रपदे लक्ष्मीनस्तां तां मणि। महालक्ष्मी स्वाहा। आदित्यवर्णे तपसोद्यातो बृहस्पतिस्थो विचोदविल्लः तस्य बलानि तपसादन्तो मायान्त्रास्माया लक्ष्मी। महालक्ष्मी स्वाहा। उभयमां देवसुखाकृतिः श्यामणिना सह प्रादुर्भूतो राष्ट्रेऽस्मिन् कृतमित्यं ददातु मे। महालक्ष्मी स्वाहा। चतुरासां लक्ष्मीनास्यां हेमभूतिं समृद्धिं च सर्वानिरुतु मे गृहात्। महालक्ष्मी स्वाहा। यन्नद्वारां धर्तसानि तपुष्टां करे शरणिं शरणिं सर्वभूतानां धामयोपाभय श्रियां। महालक्ष्मी स्वाहा। मनसा कामो आगुतिं वाचा सत्यमसीमहि भजो नाम रूप मन्द्रस्य मैश्रीर तामस। महालक्ष्मी स्वाहा। कल्मेन प्रजाभूतामय सम्भवकृतमाश्रयमोऽसे मेकुले मातरं भदमालिनीं। महालक्ष्मी स्वाहा। आपस्रं जगदानि च क्लीतावसवे गृहे निज देवी मातरं श्रियमासे मे कुले। महालक्ष्मी स्वाहा। मातरं पुष्करणिं पुष्टिं पिङ्गलां पद्मालिनीं चन्द्रां मृण्मयी लक्ष्मीं जातवेदो मया वः। महालक्ष्मी स्वाहा। आगाम्यकरणिमेष्टिं सुवर्णां हेमालिनीं सूर्यां मृण्मयी लक्ष्मीं जातवेदो मया वः। महालक्ष्मी स्वाहा। कामयाव जातवेदो लक्ष्मीं मृगां निवस्यां मृणं प्रभूतं गाहुतास्यो स्वानविन्देह मृजानः। महालक्ष्मी स्वाहा। या सुजी प्रत्तो भतुमाजो हिया जाजमनुभां सुक्तं पंचदशं च श्रीकामः सप्तं जपे। महालक्ष्मी स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालय प्रसीदा प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी स्वाहा। हिरण्यवर्णां हरिणीं सुवर्णस्त्रस्यां चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मया वः। महालक्ष्मी स्वाहा। कामयाव जातवेदो लक्ष्मीं मृगां निम्यस्यां मृणं विन्देयं कामस्वमृजानः। महालक्ष्मी स्वाहा। मध्यामस्नाद प्रमोदनीं श्रीरां देवी भवै श्रीमादेवी च स्मृतां। महालक्ष्मी स्वाहा। कामस्मृतां हृदयप्राकारां मातां ज्योतिं वृद्धां द्रव्यन्ति पद्मेस्तां पद्मूर्णां तां योपापै श्रियां। महालक्ष्मी स्वाहा। यसाजन्तिं श्रीं लोके देवजुष्टां दारां तां पद्मिनीं शरणं प्रपदे लक्ष्मीनस्तां तां मणि। महालक्ष्मी स्वाहा। आदित्यवर्णे तपसोद्यातो बृहस्पतिस्थो विचौतु बिल्वातस्य फलानि तपसान्दन्तो मायन्त्राय स्वाय लक्ष्मी। महालक्ष्मी स्वाहा। वर्धमान देवसखाकृत्यस्य मणिना सह प्रातुर्भूतो राष्ट्रेऽस्मिन् कृतमित्यं ददातु मे। महालक्ष्मी स्वाहा। चतुरासां राजष्टां लक्ष्मीनास्यां हेमभूतिं समृद्धिं च सर्वानिरुतु मे गृहात्। महालक्ष्मी स्वाहा। यन्नद्वारां द्वादशां तपुष्टां करे शरणिं शरणिं सर्वभूतानां तां योपापै श्रियां। महालक्ष्मी स्वाहा। मनसा कामो आगुतिं वाचा सत्यमसीमहि भजो नाम रूप मन्द्रस्य मैस्त्री सदामस। महालक्ष्मी स्वाहा। तद्वेन प्रजाभूतामय सम्भवकृतमाश्रियमोऽसे मे कुले मातरं पद्मालिनीं। महालक्ष्मी स्वाहा। आपद्यन्तु विघ्नानि जिघ्नीतवसमे गृहे निज देवी मातरं श्रियमासे मे कुले। महालक्ष्मी स्वाहा। मातरं मधुरणिं मुष्टिं पिङ्गलां पद्मालिनीं चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मया वः। महालक्ष्मी स्वाहा। आद्रामयकरणिमेष्टिं सुवर्णां हेमालिनीं सूर्यां मृण्मयीं लक्ष्मीं जातवेदो मया वः। महालक्ष्मी स्वाहा। कामयाव जातवेदो लक्ष्मीं मृगां यस्यां हिरण्यं विन्देयं कामस्वमृजानः। महालक्ष्मी स्वाहा। अश्ववरवां रथमध्यां हस्तिनाथ प्रमोदनीं श्रियां देवीं वहवै श्रियमादेवी जुष्पतां। महालक्ष्मी स्वाहा। कामस्वस्मितां हृदयप्राकारां मातरां ज्वलन्तीं तृप्तां द्रव्यन्ति पद्मेस्तां पद्मूर्णां तां योपापै श्रियां। महालक्ष्मी स्वाहा। लोके ते जुष्टां दानां तां पद्मीं शरणं प्रपदे लक्ष्मीनस्तां तां मणि। महालक्ष्मी स्वाहा। आदित्यवर्णे तपसोद्यातो बृहस्पतिस्थो विचोतु बिल्वातस्य फलान् तपसादन्तो मायान्त्रास्माय लक्ष्मी। महालक्ष्मी स्वाहा। उभयद्वां देशकृतस्य प्रातुर्भूतो राष्ट्रेऽस्मिन् कृतमित्यं ददातु मे। महालक्ष्मी स्वाहा। चतुरासां लाञ्जष्टां लक्ष्मीनास्यां हेमभूतिं समृद्धिं च सर्वाणि मे गृहात्। महालक्ष्मी स्वाहा। यन्नद्वारां द्वादशां तपुष्टां करे शरणिं शरणिं सर्वभूतानां दामयोपापै श्रियां। महालक्ष्मी स्वाहा। मनसा कामो आगुतिं वाचा सत्यमसीमहि भजो नाम रूप मन्द्रस्य मैश्वरस्य तामस। महालक्ष्मी स्वाहा। कर्मेण प्रजाभूतामय सम्मोगतम श्री मोहसय मे कुले मातरम प्रतमालिनीम महालक्ष्मी स्वाहा। आपस ज्ञान जगलित उसमें गृहिणी देवी मातरम श्री मोहसय मे कुले महालक्ष्मी स्वाहा। पुष्य मंगलां पद्मालिं चन्द्राफलं विलक्ष्मीं जातवेदो मयावह। महालक्ष्मी स्वाहा। आद्रामे अग्रणिं श्रीं सुरणामे मालिं सूर्यां ब्रह्मे लक्ष्मीं जातवेदो मयावह। महालक्ष्मी स्वाहा। जातवेदो लक्ष्मीं मुगां निमस्यावरणं प्रभूतं गावुदास्यो स्वानबिन्देह पुरुषानः। महालक्ष्मी स्वाहा। या शुचि प्रत्तो ऋतुमाजुयाजाजमनमः सप्तपञ्चदशं च श्रीकामसततं जपे महालक्ष्मी स्वाहा। ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीदा प्रसीदा श्रीं ह्रीं महालक्ष्मी स्वाहा। ॐ एतां विष्णोर्विचक्रामे त्रेधानि दधे पदं समूढपद्यभागं सौरे स्वाहा। नारायणाय स्वाहा। ॐ सहस्रदीर्घापुरुष सहस्रपाद स भूमिगुं सर्वश्रुत्वादिशाङ्कुलं नारायणाय स्वाहा। पुरुषय वेदगुं यद्भूतं यद्भाव्यमाहुतां यद्शेषानो यदन्येनाद्रोति नारायणाय स्वाहा। महिमातो भूतानि भारतामिदं दिवि नारायणाय स्वाहा। त्रिपादु भोधुनः ततो विक्रम निरामदासनानसनेऽभि नारायणाय स्वाहा। ततो विराट जायत विराटो जातो भूमिमतो पुरं नारायणाय स्वाहा। समृद्धां मृगदाजमापदोदा जग्रेवाय व्यानारण्या ग्राम्या च नारायणाय स्वाहा। तस्मात् नारायणाय स्वाहा। नारायणाय स्वाहा। तेन देवाय जान्तसाध्यारिकयशै नारायणाय स्वाहा। यद्पुरुषं यदधुः गतिधाभ्यकल्पयन्नामुखं किमस्यासीत् किं बाहु किमोरुपादाउचेति नारायणाय स्वाहा। ब्राह्मणोऽस्य मुखमासीत् बाहुराजान्यः नारायणाय स्वाहा। चन्द्रमा मनसोच्चाक्षसोः सूर्यो अजायत श्रोत्राद्वायुष्य प्राणस्य मुखादग्निरजायत नारायणाय स्वाहा। नाभ्या आसीत्तान्तरिक्षगं शैष्णौर्द्यौः समवतारा पद्भ्यां भूमि त्रिसाः श्रोता तथा लोकान् नारायणाय स्वाहा। विघादेवायज्ञमतान् बसन्तो शासीद्राजां शरद्धभिः नारायणाय स्वाहा। सप्तास्या सन्परिधाय स्त्रीः सप्तसमिधाः कृताः देवा यद्यगं तन्वाना अधनान् भरगं भसं नारायणाय स्वाहा। यज्ञेनायज्ञमय देवास्थानि धर्माणि प्रथमान्यासन्ना देहनागमहिमानः सजन्द्रय पूर्वे साध्याः सन्ति देवाः नारायण स्वाहा। पिष्टौर्भे त्रेधानि दधे पदं समूढपद्यभागं सुरे स्वाहा। नारायण स्वाहा। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपादः स भूमिगुं सर्वधृतत्वात् नारायणाय स्वाहा। सर्वं यद्भूतं यच्च भाव्यम् उदामृतत्वशेषानो यदन्नेनातिरोहति नारायणाय स्वाहा। एतावानस्य महिमातो जायाश्च पुरुषः पादोश्च भूतानि त्रिपादस्यामृतं देवी नारायणाय स्वाहा। पादोद्वौदयत्। पुरखः पादोऽस्येह भवत् पुनः ततो विश्वं विक्रामशासनानसने अभिनारायण स्वाहा। विराजो अधिपुरुषः सजातो अत्यरिक्त पश्चात् भूमिमथो पुरः नारायण स्वाहा। तस्मात् सर्वभूतः नारायण्या ग्राम्याश्च नारायण स्वाहा। सर्वभूतानि सामानि जगिरे छन्दागुंसि जगिरे तस्मादजायत नारायण स्वाहा। तस्मात् स्वा अजायन्त यन्त एके चोभया ततः गावो हजगिरे तस्मात् तस्मात् जाता अजावयः नारायण स्वाहा। तं जगं बहिर्वक्षन् वर्गं जातमगतः तेन देवा अयजन्त साध्यारिकयश्चै नारायण स्वाहा। मूर्खं यदतो कथिताभ्यकल्पयन्नामुखं किमजासीत् किं बाहु किमूरुपादा उच्यते नारायण स्वाहा। ब्राह्मणोऽस्यमुखमासीत् बाहुराजन्यः कृतः ऊरु तददैर्वै च पद्भ्यां गुं शूद्रो अजायत नारायण स्वाहा। चन्द्रमा मनसो जातसोः सूर्यो अजायत श्रोताद्वायुषबाणचमुखादनिरजायत नारायण स्वाहा। नाभ्या आसीद्धन्तरिक्षगुं श्रीशौद्यौः समवर्तताभ्यां भूमिसहस्रोत्रादधालोकान् अकल्पयन् नारायण स्वाहा। राज्यं ग्रेज्वैद्वः नारायण स्वाहा। परिधाय स्त्रीः सतसमिधः कृताः देवाय तन्वानाय भरान् भोगां वसुमा नारायण स्वाहा। यज्ञेन यज्ञमय देवादानि धर्माणि प्रथमानि आसन्नागं महिमा सचन्द्रपूर्वे साध्याः सन्ति देवाः। स्वाहा। इदं विष्णुर्विचक्रमे समूढ्यमस्य पागुं सुरे स्वाहा नारायणाय स्वाहा। सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपाद सभूमिगुं सर्वविसर्वाङ्गुलं नारायण स्वाहा। पुरुष एवेदगुं सर्वं यद्भूतं यजभाव्यां माउदामि तत्त्वशेषानो यदनेनाधिरोहति नारायण इदावानस्य महिमा नारायण स्वाहा। नारायण स्वाहा। ततो अधिपुरुषः स जातो अतिरिक्तपश्चात् भूमिमथो पुरः नारायण स्वाहा। सर्वभूतः नारायण स्वाहा। सर्वभूतानि सामानि जगिरे नारायण स्वाहा। जायन्त एके चोभया ततः गावो जगिरे तस्मात् जाता अजावयः नारायण स्वाहा। यज्ञं बारहिति प्रोक्षन् पुरुषं नारायण स्वाहा। पुरुषं यततो नारायण स्वाहा। ब्राह्मणो समुगमासीत् बाहुराजन्यः कृतः ऊरु तदतु जायत नारायण स्वाहा। मनसो जायतो जायत श्रोतावायुप्राणसमुखादग्निर्जायत नारायण स्वाहा। सिद्धन्तरिक्षगुं तेषां समर्वतापदयां भूमिदृशः नारायण स्वाहा। राज्यं नारायण स्वाहा। देवाय। जगदं धनवानाय वसुम्बा नारायणाय स्वाहा। जगेन सकलजान्तदेवादानि धर्माणि प्रथमान्यासन्नादेहनाकं महिमानः दशन्द्रपूर्वे साध्याः सन्ति देवाः। नारायणाय स्वाहा। इदं विष्णुविक्रमेन्द्रेधानि तदेव धर्मासमूढवसेवागुं स्वाहा। नारायणाय स्वाहा। हरिः ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपादाः नारायणाय स्वाहा। नारायणाय स्वाहा। महिमा तो जायां सबूरुगा पादो सबस्मा भूतानि पादस्यामृतं दिवि। नारायणाय स्वाहा। पादो श्रेयाभूतुनः ततो विरम्बिडामसासनानसनेऽभि। नारायणाय स्वाहा। ततो विराटजायत विराजो पूरुषाजातो भूमिमथो पुरः। नारायणाय स्वाहा। तद्ज्ञास्रोतः नारायणाय स्वाहा। नारायणाय स्वाहा। नारायणाय स्वाहा। जय नारायणाय स्वाहा। नारायणाय स्वाहा। रुद्रो अजायत। नारायणाय स्वाहा। नारायणाय स्वाहा। अंतरिक्षगों नारायणाय स्वाहा। राज्यं नारायणाय स्वाहा। नारायणाय स्वाहा। महिमानः पूर्वे साध्याः देवाः। नारायणाय स्वाहा। नारायणाय स्वाहा। हरिः ओम नारायणाय स्वाहा। नारायणाय स्वाहा। वेदावान् स महिमा तो नारायणाय स्वाहा। त्रिपादोद्भौतैर्पुरुषः पादो सेहाभूत् पुनः नारायणाय स्वाहा। ततो विराट जायत विराजो अधिपूरुषः स जातो भूमिमथो पुरः। नारायणाय स्वाहा। तस्मात् ज्ञास्रोतः सामृतं मृगराज्यं मापसुस्ताजग्रीवायव्या नारायणाय स्वाहा। तस्मात् ज्ञास्रोतरिक्षः सामान्यजगिरे छन्दागुसजगिरे तस्मात् तस्मात् जायत। गिरे तस्मात् तस्मात् जाता जावयः। नारायणाय स्वाहा। अं जज्ञं बरहित प्रोक्षं मुरुगं जातमरुतः तेन देवाय गन्धराजारिकर्षे। नारायणाय स्वाहा। यतोघं जगतो कलिदाकल्पयान्नामुखं किमस्य आसीत् किं बाहु किमुरुपादा उचेति। नारायणाय स्वाहा। मनुष्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तद्वैश्यः पृथिव्याः गुं शूद्रो अजायत। नारायणाय स्वाहा। चन्द्रमा मनसो चाक्षुषोः सूर्यो वजायत नारायणाय स्वाहा। नाभ्यासे अंतरिक्षगों लोकान कल्पयन्न। नारायणाय स्वाहा। नारायणाय स्वाहा। नारायणाय स्वाहा। देवास्थाने धर्माणि प्रथमान्य महिमानः सचन्द्रय प्रपूर्वे साध्याः सन्ति देवाः। नारायणाय स्वाहा। विष्णुभ्ये चक्रामे तेनानि देवदाम समूढपश्यभागं सुरे स्वाहा। नारायणाय स्वाहा। स्वाहा। लक्ष्मी नारायण भगवान की जय। यज्ञ नारायण भगवान की जय। अग्नि नारायण भगवान की। पूज्य पाद स्वामी गुरुदेव भगवान की। चलिए अब आप लोग जो जहां बैठे हैं एक चम्मच जल गिरा करके वहीं प्रणाम कर लें। थोड़ा सा जल गिरा करके प्रणाम कर लें। ओम अनेन हवनेन श्री लक्ष्मी नारायण महायज्ञ प्रियताम नमः। और जल गिरा करके प्रणाम कर लें। और जिसके कटोरी में चंदन है, लाल चंदन दोने में है, वो ले लेंगे और सरस्वती और गुरुजी का और ब्राह्मण का पूजन करेंगे। वहाँ गुरुजी के पास पुस्तक रखी है, वहाँ सरस्वती का पूजन होगा। वहाँ पे चंदन लगाएं, कुछ दक्षिणा चढ़ाएं। फिर स्वामी जी का पूजन करेंगे, उनको चंदन लगाएं, दक्षिणा दें। फिर सभी ब्राह्मणों को चंदन लगाएं, दक्षिणा दें। बारी बारी से यहाँ से चलेंगे। सरस्वती गुरुदेव पूजन, ब्राह्मण पूजन, सभी ब्राह्मणों को तिलक लगा के दक्षिणा देंगे। फिर अपने स्थान पे आकर के खड़े हो जाएंगे। सभी ब्राह्मण यहाँ लाइन लगा लें, सीरियल से बैठ जाएं। नारायण यहाँ जगह बनाइए, आसपास जगह बना के सब बैठ जाइए, इससे पीछे आपकी जगह बनाइए। सभी लोग सरस्वती पूजन करेंगे, गुरुदेव का पूजन करेंगे, फिर ब्राह्मणों का पूजन करेंगे। चंदन लगाएंगे पुस्तक में और वहाँ दक्षिणा चढ़ाएंगे। गुरु जी को चंदन लगा करके दक्षिणा देंगे, फिर ब्राह्मणों को दक्षिणा देंगे। चलिए आगे आगे प्रधान यजमान, उनके पीछे सभी लोग लाइन लगा लें। हाँ, यहाँ सरस्वती का पूजन करेंगे। पूज्यपाद स्वामी श्री कपिल मुनि जी महाराज का पूजन करेंगे। पूज्यपाद स्वामी जी का पूजन करने के पश्चात उनको कुछ दक्षिणा देंगे, उसके बाद ब्राह्मणों का पूजन करेंगे। अपने यहाँ से जगह बना लें। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरुवे नमः। सद्गुरु चरण कमलेभ्यो नमः। ध्यानमूलं गुरो मूर्ति पूजामूलं गुरुपदं मन्त्रमूलं गुरुवाक्यं मोक्षमूलं गुरुकृपा। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। नमो ब्राह्मण्य देवाय गौ ब्राह्मण हिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। आचार्यस्तु यथा स्वर्गे शक्रादीनां बृहस्पतिर् तथा त्वं मम यज्ञेऽस्मिन् आचार्यो भव सुव्रता। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। विप्रा। प्रसादात् धरणी धरोहम विप्र प्रसादात् कमलावरोहम विप्र प्रसादात् अजितार्तिमोहम विप्र प्रसादात् मम राम नाम। गुरुवर तेरे चरणों की श्री भोले के बगल बैठ जाएं। गुरुवर तेरे चरणों की गर धूल जो मिल जाए, गुरुवर तेरे चरणों की कर धूल जो मिल जाए, सच कहता हूँ गुरुवर, सच कहता हूँ गुरुवर, तकदीर बदल जाए, गुरुवर तेरे चरणों की कर धूल जो मिल जाए, सच कहता हूँ गुरुवर, तकदीर बदल जाए, गुरुवर तेरे चरणों की मन बड़ा चंचल है, कैसे तेरा भजन करो, मन बड़ा चंचल है, कैसे तेरा भजन करो, जितना इसे समझाओ, जितना इसे समझाओ, उतना ही मचलता है, गुरुवर तेरे चरणों की कर धूल जो मिल जाए, गुरुवर तेरे चरणों की कर धूल जो मिल जाए, सच कहता हूँ गुरुवर, सच कहता हूँ गुरुवर, तकदीर बदल जाए, गुरुवर तेरे चरणों की नजरों से गिराना ना चाहे लाख सजा देना, नजरों से गिरा देना चाहे लाख सजा देना, नजरों से जो गिर जाए, नजरों से जो गिर जाए, मुश्किल है संभल पाना, गुरुवर तेरे चरणों की कर धूल जो मिल जाए, गुरुवर तेरे चरणों की कर धूल जो मिल जाए, सच कहता हो गुरुवर, सच कहता हो गुरुवर। तकदीर बदल जाए गुरुवर तेरे चरणों की। बस एक तमन्ना है, तुम सा बने हो मेरे। बस एक तमन्ना है, तुम सा बन मेरे। मेरा दम ये निकल जाए, मेरा दम ये निकल जाए, तकदीर बदल जाए गुरुवर तेरे चरणों की, गुरुवर तेरे चरणों की। कर धूल जो मिल जाए, सच कहता हो गुरुवर, सच कहता हो गुरुवर। तकदीर बदल जाए गुरुवर तेरे चरणों की, भगवान तेरे चरणों की। कर धूल जो मिल जाए, सच कहता हो गुरुवर, सच कहता हो गुरुवर। तकदीर बदल जाए गुरुवर तेरे चरणों की। कर धूल जो मिल जाए, विप्रन के पग धोवन से जही द्वार पे कीचड़ होत है नाहे। गर्जन वेद शास्त्रन के ध्वनि से नभ मंगल गूंजत नाहि। स्वाहा स्वधा करके जन पे जन आहुति कर्म करावत नाही। सो घर है श्मशान की भांति, जहाँ सुख संपत्ति आवत नाही। श्री सद्गुरु चरण कमलेभ्यो नमः, आचार्यभ्यो नमः, भूसुराय नमः, ब्राह्मणेभ्यो नमः। बोलिए लक्ष्मी नारायण भगवान की। जय हो। जो हाथ में दोना लिए हैं कटोरी चंदन का टीका का, उसको अपने थाली में रख दें। हाथ में जिसके कटोरी है टीका वाली चंदन वाली, उसको रख दें और सभी लोग लाइन लगा लें। अब हम लोग आरती में प्रवेश करेंगे। यज्ञ नारायण भगवान का अब आरती होगा। प्रधान यजमान अपने स्थान पे जाएं, बाकी सब लोग यहाँ से लाइन लगा लें। भैया जी अपने स्थान पे आ जाएं। जय जय श्री राधे। आचार्य जी साइड आ जाएं। आचार्य जी अपने वेदी पे जाएं प्रधान यजमान। जी प्रभु। ओम ह्रीं ज्वालामालिन्यै नमः। जले ज्वाला धरे ज्वाला ज्वाला पर्वतमस्तके त्रैलोक्य व्यापिनी ज्वाला ज्वाला देवी नमोस्तुते। ज्वाला करालमत्युग्राम शेषासुदसोदनां त्रिशूलं बाधुनो भीतिर्भद्रकाली नमोस्तुते। ॐ निलगङ्गमे प्राणानां असोदसवीरगो सर्वगणगं रसाये आत्मसनि प्रजासनि पशुसनि लोकसन्। गजामौलां मे करोत्वन्नं मयोरेतो अशमाशुभात्। ओम जय जगदीश हरे स्वामी जय जगदीश हरे भक्त जनों के संकट दास जनों के संकट क्षण में दूर करे। ओम जय जगदीश हरे जो ध्यावे फल पावे तो कभी न से मन का हो स्वामी तो कभी न से मन का सुख संपत्ति हर आवे सुख भव घर आवे काष्ठ मिटे तन का। ओम जय जगदीश हरे माता पिता तुम मेरे शरण लगाओ मैं के सके हो स्वामी शरण लगाओ मैं के सके तुम बिना हो दूजा प्रभु बिना हो दूजा आस करो मैं के सकी। ओम जय जगदीश हरे तुम पूर्ण परमात्मा तुम अंतर्यामी हो बोले तुम अंतर्यामी पार ब्रह्म परमेश्वर पार ब्रह्म परमेश्वर तुम सबके स्वामी। ओम जय जगदीश हरे तुम करुणा के सागर तुम पालन करता हो स्वामी तुम पालन करता मैं मूरख फलगामी मैं सेवक तुम स्वामी कृपा करो भरता। ओम जय जगदीश हरे तुम हो एक गोचर सबके प्राणपति हो स्वामी सबके प्राणपति सब मिलो दया मैं के सब मिलो दया मैं तुमको मैं कुमति। ओम जय जगदीश हरे तेरा बांधो दुख हरता तुम ठाकुर मेरे हो स्वामी तुम रक्षक मेरे अपने हाथ उठाओ अपने हाथ उठाओ द्वार पर तेरी। ओम जय जगदीश हरे विषय विकार मिटाओ बाप हरो देवा हो स्वामी बाप हरो देवा श्रद्धा भक्ति बढ़ाओ श्रद्धा भक्ति बढ़ाओ संतन के सेवा। हरि ओम जय जगदीश हरे ओम जय जगदीश हरे स्वामी जय जगदीश हरे भक्त जनों के संकट दास जनों के संकट क्षण में दूर करे। ओम जय जगदीश हरे कर्पूर गौरम करुणावतारम संसार सारम भुजगेन्द्रहारम सदा वसन्तं हृदयारविन्दे भवं भवानीं सहितं नमामि। त्वमेव माता च पिता त्वमेव त्वमेव बन्धु च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। हरे राम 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 हरे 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 कृष्णा कृष्णा कृष्णा। केशवं केशवं राम दामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकी नायकं रामचन्द्रं हरे हरे राम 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 हरे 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 कृष्ण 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 हरे बोल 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 हरि बोल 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 हरि बोल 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 हरि बोल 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 हरि बोल ए बम बोले हर हर बम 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 बोले बम बोले बम बोले हर हर बम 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 बोले। गर्भसम्भूतं गर्भूरं लोकदेवतं मारार्तिक्यमहं गुरुवे पश्यमे वरदो भव। जलेन मण्डलीकरणं पुष्पैः जलेन शीतलीकरणं पुष्पे देवाभिवंदनं तत्पश्चात आरोग्यार्थे आरार्थिक ग्रहणम। सभी यजमान बंधु अपने अपने आसन पे खड़े हो जाएं, जहां हवन किए थे जिस वेदी पर अपने स्थान पे खड़े हो जाएं। सभी यजमान बंधु अपने अपने आसन पे खड़े हो जाएं। शास्त्री जी सबके आसन पे आरती ले जाएं, अपने अपने आसन पे हो जाएं। श्रवण जी सबको दिखा दें और धीरज शास्त्री एक आरती गेट के पास रख दें सामने। अपने आसन पे बैठ जाएं, अपने आसन के पास सब लोग खड़े रहें, सबके पास आरती जाएगी। अपने आसन के पास पहुंचे, आरती जाएगी। एक आरती की थाली बाहर गेट के पास दे दें, एक आरती की थाली धीरज जी, बाकी धीरज जी थाली बाहर दे दें। श्रवण जी सबको यज्ञशाला में दिखाएंगे। एक थाली बाहर दे दें धीरज जी, श्रवण जी सबके स्थान पे आरती दिखा दें। आरती लेने के बाद सभी यजमान हाथ में अक्षत पुष्प ले लेंगे। आरती लेने के बाद सभी यजमान अपने वेदी पर पहुंचे, हस्ते अक्षत पुष्पान गृहीत्वाह। सब लोग अक्षत पुष्प ले लें। मंत्र पुष्पांजलि। हरे ओम राजाधिराजाय प्रसयदायिने नमो वयं वैश्रवणाय कुर्महे समे कामान् काम कामाय मह्यं कामेश्वरो वैश्रवणो दधातु कुबेराय वैश्रवणाय महाराजाय नमः। हरि ओम। स्वस्ति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं भारतेशं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्याये स्यात् सार्वभौमः सर्वायुखयान्दादात् परादात् पृथिव्यै समुद्रपर्यन्तायात् एतदाधिते तदप्येषो विगेतो मरुतः परिवेष्टारो मरुतस्य वसन् गृहे आवीक्षितस्य कामबुद्धे विश्वे देवा सभासदैति। ॐ विश्वातचक्षुरुता विश्वातो मग विश्वातो बाहुरुता विश्वातत्वात्तं बाहुभ्यां धमति सम्पदत्रैर्द्या वा भूमि जनयन्त एव एकः। हरि ओम्। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। हरि ओम्। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। हरि ओम महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। हरि ओम कात्यायन्यै च विद्महे कन्याकुमार्यै च धीमहि तन्नो दुर्गे प्रचोदयात्। हरि ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। श्रीवन्दिकावकुलचाम्बकपाटलाजय पुन्नागराधिकरसारपुष्पै बिडवप्रभालतुलसीदलमाञ्जरी त्वां पूजयामि जगदीश्वर मे प्रसीद। नाना सुगन्धि पुष्पाणि जटाकालोपवानि च पुष्पाञ्जलिर्मया दत्त गृहाण परमेश्वर गृहाण जगदीश्वर। जो जहाँ प्रेम से है बोलिए अपने बेदी गणपति के पास गजानन चढ़ा दें, भगवान जो जहाँ है की वो चढ़ा दें। अपने बेदी के पास चावल फूल चढ़ा दें और प्रणाम करें। नमः सर्वहितार्थाय जगदाधार जहाँ है वहीं चढ़ा दें। साष्टाङ्गत प्रणामोऽयं दीनतवेन मया कृता। प्रेम से बोलिए विघ्न विनाशक गणेश भगवान की जय हो। अंबिका महारानी की जय हो। विष्णु भगवान की जय हो। लक्ष्मी नारायण भगवान की जय हो। कालिका देवी की जय हो। महालक्ष्मी महारानी की जय हो। विंध्याचल रानी की जय हो। अष्टभुजा महारानी की जय हो। कालिका भवानी की जय हो। गंगा मैया की जय हो। यमुना महारानी की जय हो। सरयू भवानी की जय हो। राजा रामचंद्र की जय। लखन लाल की जय। माता जानकी की जय हो। अनंत बलवंत संत श्री हनुमंत लाल की जय हो। अपने अपने माता पिता की जय हो। उपस्थित सभी भक्तगणों की जय हो। सभी जजमान बंधुओं की जय हो। सभी ब्राह्मण वृंदों की जय हो। यहाँ उपस्थित सभी जनों की जय हो। धर्म की जय हो। धर्म का नाश हो। प्राणियों में हो। विश्व का कल्याण हो। माता की जय हो। भारत माता की जय हो। सत्यनारायण भगवान की जय हो। पार्वती पताए हर हर जय फिर करने वाली मैया की सदा जय। प्रेम से बोलिए गुरुदेव भगवान की जय हो। आचार्य महाराज की जय हो। नमः पार्वती पते पते हर हर महादेव। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। करेंगे। हेलो हेलो। श्रीमन्नारायण नारायण नारायण श्रीमन्नारायण नारायण नारायण गुरुवर नारायण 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 गुरुवर नारायण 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 श्रीमन्नारायण नारायण नारायण श्रीमन्नारायण नारायण नारायण यज्ञ नारायण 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 यज्ञ नारायण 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 श्रीमन्नारायण नारायण नारायण श्रीमन्नारायण नारायण नारायण राधा नारायण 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 राधा नारायण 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 रुक्मणी नारायण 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 रुक्मणी नारायण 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 श्रीमत् नारायण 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 श्रीमन्नारायण नारायण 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 भगवान नारायण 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 श्री हरि नारायण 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 श्री हरि नारायण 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 लक्ष्मी नारायण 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 लक्ष्मी नारायण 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 श्रीमन् नारायण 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 श्रीमन् नारायण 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 भजमन् नारायण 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 भजमन नारायण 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 श्रीमन् नारायण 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 श्रीमन् नारायण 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 भजमन नारायण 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 गंगा नारायण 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 गंगा नारायण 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 यमुना नारायण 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 यमुना नारायण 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 सरस्वती नारायण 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 सरस्वती नारायण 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 श्रीमन्नारायण नारायण नारायण श्रीमन्नारायण नारायण नारायण भजमन्नारायण नारायण नारायण भजमन्नारायण नारायण नारायण श्रीमन्नारायण नारायण नारायण ऊपर नारायण नीचे नारायण ऊपर नारायण नीचे नारायण जहाँ देखो वही नारायण नारायण जहाँ देखो वही नारायण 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 भीतर नारायण बाहर नारायण भीतर नारायण जहाँ देखो वही नारायण नारायण जहाँ देखो वही नारायण नारायण। लक्ष्मी नारायण भगवान की जय हो। सभी लोग यहाँ प्रधान पीठ पे प्रणाम करते हुए स्वामी जी के पास से प्रसाद लेते हुए, आशीर्वाद लेते हुए अपने स्थान पे खड़े हो जाएं। प्रधान जी सभी यजमान यहाँ प्रधान वेदी के पास प्रणाम करते हुए स्वामी जी महाराज से आशीर्वाद लेते हुए, प्रसाद लेते हुए अपने स्थान पे खड़े हो जाएं। बारी बारी से गुरुदेव भगवान से प्रसाद लेते आप लोग अपने स्थान पे खड़े हो जाएं। स्वामी जी महाराज से प्रसाद लेते हुए, आशीर्वाद लेते हुए अपने स्थान पे खड़े हो जाएं सभी भक्तजन। सभी भक्तजन स्वामी जी को प्रणाम करते हुए, आशीर्वाद प्रसाद लेते हुए अपने स्थान पे खड़े हो जाएं। प्रसाद लेकर के अपने वेदी के पास अपने स्थान पे पहुंच जाएं। आराम आराम से बारी बारी से स्वामी जी महाराज से आशीर्वाद लेते हुए बारी बारी से सभी लोग प्रसाद लेकर अपने स्थान पे खड़े हो जाएं। जिस वेदी पे जो बैठे थे वहां पहुंच के खड़े हो जाएं। सभी प्रसाद लेकर के स्वामी जी से अपने अपने स्थान पे खड़े हो जाएं। मंत्रार्था सबला संदो पूर्णा संदो मनोरथा शत्रुणां बुद्धिनाशोऽस्तु मित्राणाम् उदयस्तव। देशौभाग्यारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि दिखो जहि। कल्याणवस्तु आरोग्यमस्तु धन धान्य समृद्धिरस्तु मनोकामना परिपूर्णरस्तु। सभी यजमान बंधु, सभी यजमान महोदय ध्यान देंगे। जो नित्य प्रति यजमान बने हैं वो तो आउबे करेंगे, पांचों दिन अवश्य आएंगे, परंतु जो यजमान बंधु प्रथम दिन यजमान बने, आज नहीं आए, कल नहीं आए, उसको पूर्णाहुति के दिन अवश्य आना है। जो यजमान कल बने थे या आज बने हैं, कल नहीं आएंगे, परसों नहीं आएंगे, तो पूर्णाहुति के दिन 28 तारीख को 28 तारीख को सभी को आना अनिवार्य है। और जो जो नहीं आ रहा है, जहाँ तक मेरी आवाज़ जा रही है इस इलेक्ट्रॉनिक मीडिया के माध्यम से या प्रिंट मीडिया के माध्यम से, जिसको भी ये पावती मिला है, यज्ञ का निमंत्रण मिला है, वो भी नहीं मिला है, वो भी यह यज्ञ नगर बस्ती समस्त जनता जनार्दन के कल्याण के लिए हो रहा है, किसी एक व्यक्ति के लिए नहीं, समस्त जिले के कल्याण के, राष्ट्र के कल्याण के लिए हो रहा है। अगर किसी को पावती नहीं मिली है, किसी को निमंत्रण नहीं गया है, तो इसमें बुलाने की आवश्यकता नहीं है। ये यज्ञ सबका है, भगवान सबके हैं, इसलिए सबको आना है। जहां तक आवाज जा रही है, पूर्णाहुति के दिन सबको अवश्य आना है। और जो आज यजमान बने हैं, कल आना चाहते हैं तो भी आए, नहीं आए तो पूर्णाहुति के दिन शुक्रवार 28 तारीख को सभी को अवश्य आना है। क्योंकि अगर 4 दिन आप नहीं आए, 5वें दिन अगर आ गए तो पूर्णाहुति के दिन पूरा फल मिल जाता है। ऐसा हमारे वेदों ने बताया है, हमारे ऋषियों मनीषियों ने बताया है कि पूर्णाहुति के दिन अगर सब लोग पहुंच जाते हैं, 7 दिन की कथा है, 7 दिन का यज्ञ है, 5 दिन का यज्ञ है, 9 दिन का यज्ञ है, आप बीच में नहीं गए, पूर्णाहुति के दिन पहुंच गए, तो यज्ञ का पूरा का पूरा फल आपको अवश्य मिलेगा। जो बीच में नहीं आ पा रहे हैं किसी कार्य से, सभी लोग पूर्णाहुति के दिन 28 तारीख को अवश्य आए। और जो यजमान नित्य प्रति आ रहे हैं उनका भी बहुत बहुत धन्यवाद। और जो एक दिन के लिए यजमान बने हैं उनको भी पूर्णाहुति के दिन 28 तारीख को अवश्य आना है। और सभी लोग पूर्णाहुति के दिन अधिक से अधिक संख्या में आए और पूर्ण के भागीदार बने। बोलिए लक्ष्मी नारायण भगवान की, अपने अपने माता पिता की, अपने अपने गुरुदेव भगवान की। कल की पूजा ठीक 8 बजे, सुबह 8 बजे सभी यजमानों को यहाँ उपस्थित होना है। सुबह 8 बजे, 8 से 12 जैसे कार्यक्रम आज चला, 3 से 6 उसी प्रकार चलेगा। सबको सुबह 8 बजे यहाँ पे आ जाना है। जो यजमान नित्य प्रति है या जो नया बनना चाहते हैं यजमान, सबको 8 बजे आ जाना है सुबह। जय जय श्री राधे, जय जय श्री राधे, जय जय श्री राधे श्याम। ಅಂದಿನ ದಿವಸ ಎಲ್ಲರೂ ಬರಬೇಕಂತ ಹೇಳಿ ಪುರೋಹಿತರು ಈಗಾಗಲೇ ಹೇಳಿದ್ದಾರೆ. ಒಂದು ಬಂದು ಎಲ್ಲ.